श्री गुरुभ्यो नमः। श्री भवानी शंकराय नमः। श्री मात्रे नमः। वंदे बोधमयं नित्यं गुरुं शंकररूपिणं यमाश्रितो हि वक्रोऽपि चंद्रः सर्वत्र वन्द्यते। साक्षात् श्री दक्षिणामूर्तिरूपिणः अस्माकं परमपूज्य गुरुवर्यान् प्रणम्य अस्माकं संस्कृतसत्रस्य शुभारम्भं कुर्मः। प्रार्थनां कर्तुं तथा गीर्वाणगीतं गातुं प्रार्थयामि अर्चना भगिनीं तथा संगीता भगिनीं। कृपया आगच्छतु। दक्षिणास्य समारंभा शंकराचार्य मध्यमा अस्मदाचार्य पर्यंता स्मर्या गुरुपरंपरा। श्रुति स्मृति पुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शंकरं लोकशंकरं। शंकरं शंकराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। परिज्ञानाश्रम श्रीगुरुशङ्कर परिज्ञानाश्रम शङ्कर सद्गुरु केशव वामन कृष्ण पाण्डुरंग आनंद परिज्ञान गुरु सद्यो जात शंकर सद्गुरु। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। ओम सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। जयति जयति गीर्वाणी सरस्वती सुरसवती। जयति जयति गीर्वाणी सरस्वती सुरसवती। सारस्वत जनमोहिनी संस्कृत सुविलासिनी। सारस्वत जनमोहिनी संस्कृत सुविलासिनी। जयति जयति गीर्वाणी सरस्वती सुरसवती। जयति जयति गीर्वाणी सरस्वती सुरसवती। सारस्वत जनमोहिनी संस्कृत सुविलासिनी। सारस्वत जनमोहिनी संस्कृत सुविलासिनी। परा पश्यन्ति रूपिणी मध्यमा सावैखरी। परा पश्यन्ति रूपिणी मध्यमा सावैखरी। व्यञ्जन स्वर रंजनी अक्षमाला विमर्शिनी। व्यञ्जन स्वर रंजनी अक्षमाला विमर्शिनी। जयति जयति गीर्वाणी सरस्वती सुरसवती। जयति जयति गीर्वाणी सरस्वती सुरसवती। सारस्वत जनमोहिनी संस्कृत सुविलासिनी। सारस्वत जनमोहिनी
वाक्शास्त्रनिवासिनी ज्ञानमोक्षप्रदायिनी ज्ञानप्रिय आराध्य देवी सारस्वत जनस्वामिनी आराध्य देवी सारस्वत जनस्वामिनी जयति जयति गीर्वाणी सरस्वती सुरसवती जयति जयति गीर्वाणी सरस्वती सुरसवती सारस्वत जनमोहिनी संस्कृत सुविलासिनी सारस्वत जनमोहिनी संस्कृत सुविलासिनी संस्कृत सुविलासिनी संस्कृत सुविलासिनी संस्कृत सुविलासिनी संस्कृत सुविलासिनी। धन्यवादः। वयं सर्वे जानीमः एकः प्रदीप्तदीपः एव केवलम् अन्यान् दीपान् प्रज्वालयितुं शक्नोति। अस्माकं ज्ञानदीपः अपि सदैव ज्वलन् स्यात्, तस्य प्रतीकं दीपप्रज्वालनेन कुर्मः। अहं प्रार्थयामि विश्वासमहोदयं, शान्तलामहोदयां तथा अन्यमान्यवरान् अपि कृपया आगत्य दीपप्रज्वालनं कर्तव्यम्। धन्यवादः। आदरणीयः विश्वासमहोदयः, आदरणीया शान्तला भगिनी, अन्ये मान्यवरजनाः तथा मम अत्यन्तप्रिय सहपाठिनः, अद्य सर्वान् अत्र दृष्ट्वा अत्यन्तम् आनन्दम् अनुभवामि। वयं सर्वे साधकाः खलु? अस्माकं कार्यं संस्कृत अभ्यासः अस्ति, पठनं पाठनं च। एतत् कार्यं शुष्कम् अस्ति वा? नैव, अत्यन्तमधुरम् अस्ति। किन्तु एतत् अधिकं मधुरतरं कर्तुम् अत्र आगता अस्ति विश्वासदम्पतिः। विश्वासमहोदयं वयं सर्वे जानीमः एव। शान्तला भगिनी प्रथमवारम् अत्र आगतवती। तयोः परिचयं कर्तुं प्रार्थयामि नलिनी भगिनीं। नलिनी भगिनी, कृपया आगच्छतु। न गुरोरधिकं तत्त्वं न गुरोरधिकं तपः गुरोपरतरं नास्ति तस्मै श्रीगुरवे नमः।
ಓಂ ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಶ್ರೀ ಭವಾನಿ ಶಂಕರಾಯ ನಮಃ. ಶ್ರೀ ಮಾತ್ರೇ ನಮಃ. ಸರ್ವೇಭ್ಯೋ ನಮಃ. ವೇದಿಕಾಯಾಂ ಉಪಸ್ಥಿತಾನಾಂ ಗಣ್ಯಾನಾಂ ತಥೈವ ಭವತಾಂ ಸ್ವಾಗತಂ ಕರ್ತುಂ ಅತ್ರ ಸ್ಥಿತಾ ಅಸ್ಮಿ. ಪ್ರಥಮತಯಾ ಡಾಕ್ಟರ್ ವಿಶ್ವಾಸ್ ಮಹೋದಯಸ್ಯ ಹಾರ್ದಂ ಸ್ವಾಗತಂ ವ್ಯಾಹರಾಮಿ. ಡಾಕ್ಟರ್ ವಿಶ್ವಾಸ್ ಮಹೋದಯಃ ಮಂಗಳೂರ್ತಃ ಆಗತವಾನ್, ವಯಂ ಸರ್ವೇ ಜಾनीमः. ಡಾಕ್ಟರ್ ವಿಶ್ವಾಸ್ ಮಹೋದಯಃ ಬಹುಕಾಲತಃ ಸಂಸ್ಕೃತಕ್ಷೇತ್ರೇ ಕೃಷಿಂ ಕುರ್ವನ್ अस्ति. ಅನೇನ ಮಹೋದಯೇನ ದಶಾಧಿಕಗ್ರಂಥಾಃ ರಚಿತಾಃ. ತಥೈವ ಕೇಂದ್ರ ಸಾಹಿತ್ಯ ಅಕಾಡೆಮಿ ಪ್ರಶಸ್ತಿಮಪಿ ಪ್ರಾಪ್ತ. ಮಹೋದಯಃ ಅತ್ರ ಆಗತ್ಯ ಅಸ್ಮಾನ್ ಬೋಧಯಿತ್ವಾ ಅಸ್ಮಾಕಂ ಅಧ್ಯಯನೆ ಅಧ್ಯಾಪನೆ ತಥೈವ ಪ್ರಶಿಕ್ಷಣಕಾರ್ಯೆ ಸಹಾಯಂ ಕುರ್ವನ್ अस्ति. अतः वयं सर्वे सन्तुष्टाः स्मः. अधिकं वक्तुं शब्दाः न सन्ति महोदय. अनन्तरं डॉक्टर शान्तला भगिनी मम शिक्षिका अपि, तथैव सः अपि मम शिक्षकः. मम अति सन्तोषः भवति एतयोः दम्पत्योः स्वागतकार्ये. डॉक्टर शान्तला भगिनी साहित्यविषये विदुषी अस्ति. कर्नाटकमुक्तविद्यालयतः स्नातकोत्तरपदवीं प्राप्तवती अस्ति. राष्ट्रीयसंस्कृतसंस्थानतः विद्यावारिधिः इति उपाधिना सम्मानिता अस्ति. प्रकृतं मंगलूरुनगरे केनरा महाविद्यालये संस्कृतविभागस्य अध्यक्षा सती अध्यापयन्ती अस्ति. न केवलं तद् संस्कृतभारत्यायाः कार्यकर्त्री अपि अस्ति. अनन्तरं भिन्नभिन्नसंस्थाः सन्ति. BSNL, MRPL, अनन्तरम् आयुर्वेद महाविद्यालय, सर्वत्र गत्वा संस्कृतं पाठयित्वा संस्कृतस्य प्रसारं कुर्वती अस्ति. अनन्तरं तत्रतः जनानां कृते प्रेरणां दत्वा बहवः इदानीं संस्कृतभाषायां MA कृतवन्तः, काव्यं पठितवन्तः, साहित्यं तथैव अन्यत् किमपि भगिनी सर्वमपि बोधयन्ती अस्ति. मम अपि प्रेरिका अस्ति. अतः अतीव सन्तोषः भवति भवतीम् अत्र स्वागतं कर्तुं. भवत्याः हार्दं स्वागतम्. इदानीं मुख्यप्रबन्धकः नारायण मल्लापुर महोदयस्य हार्दं स्वागतं. प्रबन्धकः भवानी शंकर महोदयस्य हार्दं स्वागतं. तथैव प्रकाश हट्टंगडी महोदयस्य अपि हार्दं स्वागतम्. इदानीं भवतां सर्वेषां हार्दं स्वागतम्. अत्र अपि एते अपि तथैव गुरुवर्याणाम् अनुग्रहेण तेषां मार्गदर्शनेन प्रेरणां प्राप्य सर्वत्र अध्ययनम् अध्यापनं कुर्वन्तः सन्ति. तथैव पाठयन्तः सन्ति. पुस्तकानि रचितवन्तः, स्तोत्राणि रचितवन्तः. अतः सर्वेषां हार्दं स्वागतम्. अद्य आरभ्य दिनत्रयात्मकसंस्कृतशिबिरं भवति. उत्तमरीत्या अस्माकम् अध्ययनं भवतु इति गुरुचरणारविन्दयोः प्रार्थयित्वा स्वागतभाषणं समापयामि. डॉक्टर विश्वासमहोदयं कृपया अत्र आगत्य पाठस्य आरम्भं कर्तुं प्रार्थयामि. धन्यवादः. वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ. जगतः मातापितरौ पार्वती परमेश्वरौ प्रणम्य तावेव भवानी शंकरौ प्रणम्य. भवानी सहितः शंकरः, भवानी शंकरः एकवचनं भवितुमर्हति. भवानी च शंकरश्च भवानी शंकरौ इति द्विवचनमपि भवितुमर्हति. अतः वदन्नस्मि भवानी शंकरौ प्रणम्य. परमपूज्यानां सद्योजात शंकराश्रमस्वामिपादानां
ಚರಣಾರವಿಂದಯೋಃ ಭಕ್ತಿಪೂರ್ವಕಾನ್ ಪ್ರಣಾಮಾನ್ ಸಮರ್ಪ್ಯ ವರ್ಗೆ ಕಿಂಚಿತ್ ಪಾಠನಸ್ಯ ಆರಂಭಂ ಕರ್ತುಂ ಅಹಂ ಉತ್ಸಹೆ. ಗತೆ ವರ್ಷೆ ಏತೇಷು ಏವ ದಿನೇಷು ವಯಂ ಅತ್ರ ಸಮ್ಮಿಲಿತಾಃ ಆಸ್ಮ. ತೇಷು ಬಹವಃ ಅತ್ರ ಸಂತಿ ಇತಿ ಅಹಂ ಚಿಂತಯಾಮಿ. ಗತೆ ವರ್ಷೆ ಅಸ್ಮಾಭಿಃ ರಘುವಂಶಸ್ಯ ಅಧ್ಯಯನಂ ಕೃತಮಾಸೀತ್. ಸಮಗ್ರಸ್ಯ ರಘುವಂಶಸ್ಯ ನ, ರಘುವಂಶಸ್ಯ ಕೇಷಾಂಚಿತ್ ಸರ್ಗಾಣಾಂ ಕೇಚನ ಶ್ಲೋಕಾಃ ಅಸ್ಮಾಭಿಃ ಕಿಂಚಿದಿವ ಸ್ಪೃಷ್ಟಾಃ ಆಸನ್. ಬಹು ಗಾಢಂ ಅಧ್ಯಯನಮಪಿ ನಾಸ್ತಿ. ಕಾಂಶ್ಚಿತ್ ಶ್ಲೋಕಾನ್ ಜ್ಞಾತವಂತಃ, ಕಂಚಿತ್ ಕಥಾಭಾಗಂ ಜ್ಞಾತವಂತಃ, ತಾವತ್ ಅಧ್ಯಯನಂ ಕೃತಮಾಸೀತ್. ಅಸ್ಮಿನ್ ವರ್ಷೆ ಕಸ್ಯ ಅಧ್ಯಯನಂ ಕುರ್ಮಃ ಇತಿ ಯದಾ ವಿಚಾರಃ ಪ್ರವೃತ್ತಃ, ತಸ್ಯೈವ ಕಾಳಿದಾಸಸ್ಯ ದ್ವಿತೀಯಸ್ಯ ಮಹಾಕಾವ್ಯಸ್ಯ ಕುಮಾರಸಂಭವಸ್ಯ ಅಧ್ಯಯನಂ ಕುರ್ಮಃ ಇತಿ ನಿರ್ಣಯಃ ಕೃತಃ. ಅಸ್ಮಿನ್ ಚಕ್ರೇಪಿ ತಥೈವ. ಕುಮಾರಸಂಭವ ಮಹಾಕಾವ್ಯಂ ತು 17 ಸರ್ಗಾತ್ಮಕಂ ಮಹಾಕಾವ್ಯಮಸ್ತಿ. ಸಮಗ್ರಸ್ಯ ಅಧ್ಯಯನಂ ಕರ್ತುಂ ವರ್ಷಮಪೇಕ್ಷಿತಂ ಭವತಿ. ಕೇಚನ ಮಾಸಾಃ ಅಪೇಕ್ಷಿತಾಃ ಏವ. ತತ್ರಾಪಿ ಕಾಂಶ್ಚಿತ್ ಅಧ್ಯಾಯಾನ್ ಚಿತ್ವಾ, ಸರ್ಗಾನ್ ಚಿತ್ವಾ, ತತ್ರಾಪಿ ಕಾಂಶ್ಚಿತ್ ಶ್ಲೋಕಾನೇವ ಚಿತ್ವಾ ಕಶ್ಚನ ಸಂಗ್ರಹಃ ಕೃತಃ ಅಸ್ತಿ. ಭವತಾಂ ಹಸ್ತೆ ಯತ್ ಪುಸ್ತಕಮಸ್ತಿ ಕುಮಾರಸಂಭವ ಮಹಾಕಾವ್ಯಂ, ತತ್ರ ಚಿತಾಃ ಭಾಗಾಃ ಇತಿ ಲಿಖಿತಮಸ್ತಿ. ಇದಮೇವ ಕುಮಾರಸಂಭವ ಮಹಾಕಾವ್ಯಂ ನೈವ, ತತಃ ಚಿತಾಃ ಕೇಚನ ಭಾಗಾಃ ಸಂತಿ. ಏತೇಷಾಂ ಚಿತಾನಾಂ ಭಾಗಾನಾಂ ತತ್ರ ವಿದ್ಯಮಾನಾನಾಂ ಶ್ಲೋಕಾನಾಂ ಅಭ್ಯಾಸಂ ಕರ್ತುಂ ವಯಂ ಪ್ರಯತ್ನಂ ಕುರ್ಮಃ. ಪುನಃ ನಿವೇದಯಾಮಿ, ಯತ್ರ ಕುತ್ರಾಪಿ ಸಂಶಯ ಭವತಿ ಚೇತ್ ಸಂಕೋಚಃ ನ ಕರಣೀಯಃ. ಪೃಚ್ಯತಾಂ, ಕಾಮಂ ಪ್ರಶ್ನುಮರ್ಹಂತಿ, ಮಧ್ಯೆ ಮಧ್ಯೆ ಪ್ರಶ್ನಾನ್ ಪ್ರಶ್ನುಮರ್ಹಂತಿ. ನಿದ್ರಾ ತು ನ ಕರಣೀಯ ನಿವೇದನಂ. ಸಾಧು. ಕಾಳಿದಾಸಃ ಮಹಾಕಾವ್ಯದ್ವಯಂ ರಚಿತವಾನ್ ವಯಂ ಜಾनीमः. ಸಂಸ್ಕೃತೆ ಪಂಚಮಹಾಕಾವ್ಯಾನಿ ಇತಿ ಯಾನಿ ಪ್ರಸಿದ್ಧಾನಿ ಸಂತಿ, ತೇಷು ಮಹಾಕಾವ್ಯದ್ವಯಂ ಕಾಳಿದಾಸಸ್ಯ ಏವ. ರಘುವಂಶಂ ತಥೈವ ಕುಮಾರಸಂಭವಂ, ಏತದ್ ದ್ವಯಂ ಕಾಳಿದಾಸಸ್ಯೈವ. ತತ್ರ ದ್ವಯಮಪಿ ಅತ್ಯುತ್ಕೃಷ್ಟಮೇವ, ತತ್ರ ಸಂಶಯಃ ನಾಸ್ತಿ. किन्तु द्वयोर्मध्ये किञ्चित् वैलक्षण्यमस्ति. अस्माकं गुरवः निरूपयन्ति इमं विषयम्, उक्तवन्तः कदाचित्. रघुवंशमहाकाव्यं यदस्ति बहुनायकप्रधानं काव्यं. तत्र बहवः नायकाः भवन्ति. यथा नाम एव वदति, रघुवंशे जातानां बहूनां राज्ञां चरित्रं तत्र वर्णितमस्ति. दिलीपः, तस्य पुत्रः रघुः, तस्य पुत्रः अजः, दशरथः, श्रीरामः, कुशः, अतिथिः, येन क्रमेण अग्रे अग्निवर्णपर्यन्तं बहूनां महाराजानां चरित्रं तत्र वर्णितमस्ति. अतः एकया दृष्ट्या रघुवंशमित्युक्ते बहूनां राज्ञां चरित्राणां कश्चन कदम्बः, गुच्छः अस्ति सः रघुवंशं. किन्तु कुमारसंभवं तु अस्ति एकनायकप्रधानं. नाम एव सूचयति, अत्र कुमारसंभवः एव मुख्यः विषयः अस्ति. कुमारस्य संभवः. कुमारः नाम षण्मुखः, स्कन्दः यः अस्ति, तस्य संभवः. संभवः नाम उत्पत्तिः. कुमारस्य उत्पत्तिमेव मनसि निधाय संपूर्णं काव्यं तथैव ग्रथितमस्ति. कुमारसंभवस्य का आवश्यकता सञ्जाता, कथं तद् सञ्जातं, सः तेषाम् अपेक्षां कथं पूरितवान्.
ಲೋಕೆ ತಾರಕಾಸುರನಾಮಕಸ್ಯ ರಾಕ್ಷಸಸ್ಯ ಮಹತಿ ಪೀಡಾ ಆಸೀತ್ ತದಾ ದೇವಾಃ ಸರ್ವೇಪಿ ಪೀಡಿತಾಃ ಅಭವನ್ ತದರ್ಥಂ ತೇ ಸರ್ವೇ ತತಃ ನಿವಾರಣಂ ಪ್ರಾಪ್ತುಂ ಬ್ರಹ್ಮಣಃ ಸಮೀಪಂ ಗತವಂತಃ ಬ್ರಹ್ಮಾಣಂ ನಿವೇದಿತವಂತಃ ಬ್ರಹ್ಮ ಉಕ್ತವಾನ್ ತಾರಕಾಸುರಸ್ಯ ಮಾರಣಂ ತು ಸ್ಕಂದೇನೈವ ಕರಣೀಯಂ ಸ್ಕಂದಃ ಇತೋಪಿ ನ ಜಾತಃ ಏವ ಷಣ್ಮುಖೇನ ಕೇವಲಂ ತಸ್ಯ ಮಾರಣಂ कारयितुं ಶಕ್ಯತೆ ಅಹಂ ಕದಾಚಿತ್ ಶಕ್ನುಯಾಂ ಬ್ರಹ್ಮಣಃ ಕಥನಮಸ್ತಿ ಮಯಾ ಏವ ತಸ್ಮೈ ಜೀವಪ್ರದಾನಂ ಕೃತಮಸ್ತಿ ಸಹ ಪೋಷಿತಃ ಅಸ್ತಿ ತಾದೃಶಸ್ಯ ಮಾರಣಂ ಮಯಾ ಏವ ಕರ್ತುಂ ನ ಶಕ್ಯತೆ ಪ್ರಸಿದ್ಧಂ ಏಕಂ ವಾಕ್ಯಂ ಕಾಳಿದಾಸಃ ಲಿಖತಿ ವಿಷವೃಕ್ಷೋಪಿ ಸಂವರ್ಧ್ಯ ಸ್ವಯಂ ಛೇತ್ತುಮಸಾಂಪ್ರತಂ ಗೃಹೇ ಏಕಂ ವೃಕ್ಷಂ ವರ್ಧಯತಿ ಇತಿ ಚಿಂತಯತು ವೃಕ್ಷಃ ವರ್ಧಮಾನಃ ಭವತಿ ಪ್ರತಿದಿನಂ ಜಲಸೇಚನಂ ಕೃತ್ವಾ ಯದಾ ಸಹ ವೃಕ್ಷಃ ವರ್ಧತೆ ಅನಂತರಂ ಜ್ಞಾಯತೆ ಸಹ ವೃಕ್ಷಃ ವಿಷವೃಕ್ಷಃ ಅಸ್ತಿ ಇತಿ ಕಿಂತು ವಿಷವೃಕ್ಷಃ ಏವ ಚೇದಪಿ ಸ್ವಯಂ ಜಲದಾನೇನ ಯಸ್ಯ ಪೋಷಣಂ ಕೃತಮಸ್ತಿ ತಸ್ಯ ಮಾರಣಂ ಕರ್ತುಂ ನ ಶಕ್ಯಂ ವಿಷವೃಕ್ಷೋಪಿ ಸಂವರ್ಧ್ಯ ಸ್ವಯಂ ಛೇತ್ತುಂ ಅಸಾಂಪ್ರತಂ ಏವಮೇವ ತಾರಕಾಸುರಃ ಮಯಾ ಏವ ಪೋಷಿತಃ ಅಸ್ತಿ ಇತ್ಯುಕ್ತೆ ವರದಾನಾದಿಕಂ ಕೃತ್ವಾ ಸಹ ಮಯಾ ಏವ ಪೋಷಿತಃ ಅಸ್ತಿ ಇದಾनीं तस्य मारणं मया क्रियते चेत् एतद् उचितं न अतः तस्य मारणं करणीयं चेत् स्कन्दस्य जननं भवेत् स्कन्दस्य जननं कथं भवेत् इति चेत् पार्वती परमेश्वरयोः पुत्ररूपेण भवेत् परमेश्वरस्य विवाहः भवेत् परमेश्वरस्य विवाहः भवेत् इत्युक्ते तस्य पत्नी न आसीत् वा इति चेत् आसीत् पूर्वतने जन्मनि पत्नी आसीत् भवपूर्वपत्नी भवानी भवस्य पूर्वतनी पत्नी पूर्वतने जन्मनि शंकरस्य पत्नी सती देवी आसीत् सा सती दक्षयज्ञे स्वकीयं शरीरं हुतवती तां कथां वयं जानीमः इति मन्ये शंकरस्य पत्नी दक्षस्य पुत्री दाक्षायणी सती इति तस्याः अन्यत् नाम कदाचित् दक्षप्रजापतिः कञ्चित् यज्ञं कृतवान् तस्मिन् यज्ञे अन्येषां सर्वेषाम् आह्वानं कृतवान् शङ्करस्य आह्वानं न कृतवान् जामातुः शङ्करस्य आह्वानं न कृतवान् बुद्ध्या एव तस्य अवमाननं करणीयमिति बुद्ध्या सह शङ्करस्य जामातुः आह्वानं न कृतवान् तो तस्य अध्वरदिनं सन्निहितं पार्वत्याः गृहस्य पुरतः एव अस्माकं प्रदेशे यक्षगानानि भवन्ति यक्षगाने एतं प्रसङ्गं बहु सुन्दरतया दर्शयन्ति यानी पार्वत्याः गृहस्य पुरतः एव बहवः विप्राः गच्छन्तः भवन्ति यज्ञनिमित्तं दक्षस्य आश्रमं प्रति तदा पार्वती पृच्छति के भवन्तः कुत्र गच्छन्ति किमर्थम् इति ते वदन्ति दक्षस्य यज्ञं गच्छन्तः स्मः इति तदा पार्वती चिन्तयति मम पितुः गृहे यज्ञः भवति मम आह्वानं न कृतं सा चिन्तयति तस्याः मातृगृहस्य वात्सल्य महती प्रीतिः भवत्येव यद्यपि आह्वानं न कृतं तथापि केनचित् कारणेन विस्मृतं स्यात् आह्वानं दातुं मया गन्तव्यमेव गच्छामि इति निर्णयं कृत्वा पतिं प्रार्थयते गच्छामि किं भवान् अपि आगच्छति वा इति शङ्करः वदति मम आह्वानं नास्ति अहं नागमिष्यामि इति वदति भवत्याः अपि गमनं मास्तु इति सः वदति किन्तु सा मातृगृहगमनवाञ्छां सोढुं न शक्नोति सा तत्र गच्छति एव पार्वती न सती सा दाक्षायणी तदा तत्र गच्छति तत्र अवमाननं प्राप्नोति तत्र दक्षस्य सूचनानुसारं तस्याः माता वा अन्ये बान्धवाः केऽपि तया सह सम्भाषणमेव न कुर्वन्ति सा सम्भाषणस्य आरम्भं करोति चेदपि ते तस्याः मुखं न पश्यन्ति सर्वथा अपमाननं प्राप्नोति तदा सा पश्चात्तापम् अनुभवति पत्या एव मुक्तमासीत् तथापि अहम् आगतवती इति मत्वा दुःखेन सा तत्रैव यज्ञकुण्डे पतित्वा स्वशरीरत्यागं करोति सो सतीदेवी स्वकीयान् प्राणान् तत्रैव परित्यक्तवती अतः इदानीं शङ्करस्य पत्नी नास्ति इदानीं ब्रह्मा किं वदन् अस्ति शङ्करस्य यः पुत्रः भविष्यति स्कन्दः सः केवलं तारकासुरं मारयितुं शक्नोति
तस्य पत्नी इदानीं नास्ति, सा इदानीं कुत्र अस्ति इति चेत् सा एव सती देवी अग्रिमजन्मनि हिमालयस्य पुत्री भवति। पर्वतस्य पुत्री इति कारणतः पार्वती सा हिमालयस्य पुत्रीरूपेण सा जन्म प्राप्नोति। ब्रह्मा सूचयति सा इदानीं पार्वतीरूपेण जन्म प्राप्तवती अस्ति। पार्वत्याः परमेश्वरस्य च परिणयः करणीयः। तदनन्तरं स्कन्दस्य जननं भवति, कुमारसम्भवः भविष्यति। एवं जातः कुमारः तारकासुरं मारयिष्यति। एवं ब्रह्मा सूचनां ददाति। तावता कालिदासः कुमारसम्भवपर्यन्तं वर्णनं कृतवान् अस्ति। आरम्भः कथं भवति इति किञ्चित् वक्तुम् इच्छामि। अस्माकं गुरूणां मुखात् यत् श्रुतं तद् केवलम् अहं वदन्नस्मि। सोति नागराजमहोदयः इति अस्माकं गुरुः अस्ति, बहु सुन्दरम् उपन्यासं करोति एतादृशविषयेषु। सः वदति कालिदासस्य कुमारसम्भवस्य आरम्भः कथं भवति इति चेत् हिमालयस्य वर्णनं, ततः काव्यस्य आरम्भः भवति। आरम्भे मया वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ इति श्लोकः उक्तः। सः श्लोकः कुत्रत्यः इति चेत् रघुवंशमहाकाव्यस्य प्रथमः श्लोकः सः अस्ति। पार्वती परमेश्वरयोः नमस्कारः क्रियते। काव्यस्य आरम्भे मङ्गलाचरणं क्रियते। कुमारसम्भवस्य आरम्भे किं करोति कालिदासः? देवस्य नमस्कारं न करोति। मङ्गलाचरणस्य प्रकाराः भवन्ति। आशीर्नमस्क्रिया वस्तुनिर्देशः वा मङ्गलाचरणम् इति। नमस्कारोऽपि भवितुमर्हति अथवा वस्तुनः निर्देशः। कस्यचित् वस्तुनः निर्देशः क्रियते चेत् तदपि मङ्गलाचरणं भवितुमर्हति। अतः अस्मिन् कुमारसम्भवमहाकाव्ये कालिदासः आरम्भे महतः वस्तुनः निर्देशं करोति। किं तत् महत् वस्तु इति चेत् हिमालयः, महान् हिमालयः यः अस्ति, यः च देवतात्मा हिमालयः अस्ति, सामान्यः न। तादृशस्य हिमालयस्य निर्देशं कृत्वा तदेव मङ्गलाचरणम् इति कृत्वा कालिदासः अनन्तरम् आरम्भं करोति। तथैव अन्यथा किं भवेत् इति चेत् देवाः सर्वेपि गत्वा ब्रह्माणं निवेदयन्ति, तथा काव्यस्य आरम्भः भवेत्। तथा सः कृतवान् अस्ति। प्रथमं हिमालयस्य निर्देशं करोति। हिमालयः अस्ति, हिमालयस्य वर्णनं बहुभिः श्लोकैः बहु सम्यक् कृतमस्ति। वयमत्र समयाभावात् तत्सर्वं परिहरामः। अधिकं वर्णनं किमपि नास्ति। केवलम् एकं श्लोकमेव स्वीकृतवान् अस्मि प्रथमसर्गतः। तथा तस्य हिमालयस्य पत्नी अस्ति मेनादेवी, मेनका इत्यपि तस्याः नाम अस्ति। तयोः पुत्री एषा एव दक्षस्य पूर्वतन पुत्री, दक्षस्य पुत्री दाक्षायिणी सती या अस्ति, सा इदानीं पर्वतस्य पुत्रीरूपेण जन्म प्राप्तवती अस्ति। सा एव पार्वती। सा कदाचित् पित्रा सह यदा आसीत् तदा देवर्षिः नारदः तत्र आगमिष्यति। नारदः आगत्य सः वदति, देवकार्यनिमित्तमेव सः आगतः, सः जानाति, सः वदति एतस्याः विवाहकालः सन्नीतः अस्ति, योग्यः वरः कः इति चेत् शङ्करः एव, शङ्कराय एतां दातुमर्हति इति सः हिमालयं सूचयति। हिमालयः तदनन्तरं पार्वतीम् आदिशति। पार्वती शिवमुद्दिश्य तपः कर्तुं गच्छति। तन्मध्ये एकं कार्यं सूचयति, ब्रह्मापि सूचयति, भवद्भिः शिवस्य मनः पार्वत्यां लीनं यथा भवेत्, पार्वत्या आकृष्टं यथा भवेत् तथा प्रयत्नः करणीयः इति। तदर्थं देवादयः सर्वे, इन्द्रः मन्मथं स्मरति झटिति। मन्मथः तदा अनुक्षणं तत्र आविर्भूतः भवति। किं कार्यं करणीयम् इति बहु पराक्रमवर्णनं। यक्षगानं बहु प्रसिद्धम् अत्र दक्षिणकन्नडे उत्तरकन्नडे। तथा वदन्नस्मि, मन्मथस्य ओड्डोलग इति वदामः, तस्य प्रवेशः भवति चेत् सः बहु किं करणीयम्, अहं सर्वं कर्तुं शक्नोमि बहु वदति।
लोके सर्वेपि जनाः किमपि अखण्डं वस्तु अस्ति चेत् खण्डितुं शक्नुवन्ति, किन्तु अहं तादृशः यः खण्डितं वस्तुद्वयम् अखण्डं कर्तुं शक्नोमि, द्वयोः मेलनं कारयितुं शक्नोमि इति पराक्रमस्य वर्णनं सः करोति। तदनन्तरम् इन्द्रः वदति पार्वतीपरमेश्वरयोः परिणयः कारणीयः अस्ति, अतः शिवस्य उपरि भवता बाणप्रयोगः करणीयः इति मन्मथः अङ्गीकरोति। अत्रान्तरे पार्वती तपसः निमित्तं शिवस्य आश्रमम् आगच्छति। शिवः तपः कुर्वन् भवति, पार्वती तस्य परिचर्यां कुर्वती भवति। तदा एव मन्मथः शङ्करस्य उपरि बाणप्रयोगं करोति। शङ्करः किञ्चित् तपसः विचलितः भवति, सर्वमस्ति अत्र, क्रमशः पठामः। तदा सः तपसः भङ्गस्य कारणं किमिति नेत्रे उद्घाट्य पश्यति, पुरतः मन्मथः दृश्यते। तदा सः नेत्राणि उद्घाट्य पश्यति, तृतीयं नेत्रमपि उद्घाट्य पश्यति। अतः तृतीयनेत्रात् यः अग्निः निःसृतः तेन अग्निना सः मन्मथः दग्धः भवति, मन्मथस्य दाहः भवति। तदनन्तरसर्गे मन्मथस्य यदा दाहः भवति, पार्वती चिन्तयति मम रूपेण किम्, अतः मम रूपेण शिवं वशीकर्तुं न शक्नोमि, अतः तपसा एव इति कृत्वा सापि पुनः तपः कर्तुं गच्छति। अत्र अनन्तरे मन्मथस्य मरणानन्तरं रतिः अत्यन्तं विलापं करोति। रतिविलापः इत्येव एकः सर्गः अस्ति। रघुवंशमहाकाव्ये अजविलापः इति एकः सर्गः अस्ति। अजः तस्य पत्नी इन्दुमती यदा मृता अभवत् तदा अजः विलापं करोति। अत्र मन्मथः यदा मृतः अभवत् रतिः विलापं करोति। अस्माकं गुरवः एतमंशमपि वदन्ति, पतिं विना पत्न्याः स्थितिः कीदृशी भवति, पत्नीं विना पत्युः स्थितिः कीदृशी भवति, तस्य वर्णनं सम्यक् कृतमस्ति कालिदासेन। एकत्र अजविलापः, अन्यत्र रतिविलापः, एतद् सर्गद्वयेन बहु सम्यक् कृतमस्ति इति। तत्पश्चात् पार्वती तपश्चर्याम् आचरति, शिवमुद्दिश्य सा तपः आचरन्ती भवति। शिवः तस्याः तपसा सन्तुष्टः भवति। तपसा सन्तुष्टः सः ब्रह्मचारिवेषेण पार्वत्याः समीपम् आगच्छति। कश्चन सामान्यः ब्रह्मचारी इव आगच्छति। सः आगत्य पार्वतीं पश्यति, सम्भाषणं करोति, किं करोति किमर्थम् इति सर्वं पृच्छति। तद् सम्भाषणादिकम् अत्यन्तं रमणीयमस्ति, वयं क्रमशः जानीमः। सा वदति ईश्वरः अस्ति, तं परिणेतुम् इच्छामि इति। ब्रह्मचारी शिवः स्वयमेव बहुभिः श्लोकैः शङ्करं निन्दति। सः किं जानाति, सः मूर्खः, सः सामान्यः, यस्य धर्तुं वस्त्राणि अपि न सन्ति, तादृशं किमर्थं परिणयति इति बहूनि वचनानि वदति। अन्ते पार्वती कुपिता भवति। एतादृशवचनानि श्रोतुमपि अहं न इच्छामि, आलि निवार्यतां, हे सखी एतं निवारयतु इत्युक्त्वा सा अन्यत्र गच्छति। तदा झटिति शिवः ब्रह्मचारिवेषं परित्यज्य साक्षात् परशिवरूपेण प्रत्यक्षः भवति। अतीव सन्तुष्टः भवति, विवाहम् अङ्गीकरोति। झटिति सः गान्धर्वविवाहं न करोति। अनन्तरं सः विवाहविषये सम्भाषणं कर्तुं सः सप्तर्षीन् अनन्तरं हिमालयं प्रति प्रेषयति। हिमालयं प्रति अतीव व्यवस्थितरूपेण कालिदासः, विवाहः करणीयः चेत् वधूवरयोः अङ्गीकारः भवेत्, तर्हि अपि ज्येष्ठानां सर्वेषाम् अनुमोदनं भवेत्, क्रमशः एव सर्वं भवेत् इति कृत्वा सः देवर्षीन् तत्र प्रेषितवान् भवति शङ्करः। अतः देवर्षयः तत्र गत्वा सप्तर्षयः हिमालयेन सह सम्भाषणं कुर्वन्ति। अन्ते अङ्गीकारः भवति, शिवपार्वत्योः विवाहः भवति। तदनन्तरं कुमारस्य सम्भवः भविष्यति। तदनन्तरं एतावान् कथाभागः 8 सर्गेषु समापितः अस्ति। अतः कालिदासः कुमारसम्भवपर्यन्तमेव लिखितवान् 8 सर्गान्। अन्यान् सर्गान् अन्ये केऽपि लिखितवन्तः इति कश्चन वादोऽपि अस्ति। कश्चन वादः अस्ति। किमर्थमिति चेत् काव्यस्य नाम किमस्ति, कुमारसम्भवः। कुमारसम्भवः 8मे सर्गे सम्भवति, काव्यस्य नाम सार्थकम् अभवत् इति।
तस्मात् कालिदासः तावत्पर्यन्तमेव लिखितवान् इत्यपि वदन्ति केचन। तथा न स उद्देशकुमारसम्भवस्य कारणं किं निमित्तमस्ति? तारकासुरस्य वधनिमित्तं। तारकासुरस्य वधः कुत्र अस्ति? अन्ते अस्ति। अतः 17 सर्गपर्यन्तमपि कालिदास एव लिखितवान् इति अन्योपि कश्चन वादः अस्ति। भवतु नाम मल्लिनाथः यः कालिदासस्य काव्यानां व्याख्यानं रचितवान् सोपि 8 सर्गपर्यन्तमेव व्याख्यानं लिखितवान्। सोपि एकः विशेषः अस्ति। कथमपि भवतु आहत्य तारकासुरस्य मारणपर्यन्तं कथाभागः अस्मिन् महाकाव्ये अस्ति। वयम् अस्माकं सौकर्यवशात् अत्र आरम्भस्य 5 सर्गाः ये सन्ति तेभ्यः 5 सर्गेभ्यः प्रायः 6 सर्गादपि किञ्चिदस्ति इति कांश्चित् श्लोकान् चित्वा अत्र सङ्ग्रहं कृतवन्तः स्मः। अत्र वयं पार्वत्याः तपश्चर्या अनन्तरं तत्र शिवस्य आगमनं, द्वयोः सम्भाषणं, तदनन्तरं सप्तर्षीणां हिमालयस्य सम्भाषणं, विवाहस्य निर्णयः, तावत्पर्यन्तं कथाभागं वयमत्र एतेषु 3 दिनेषु पठितुं प्रयत्नं कुर्मः। कियत्पर्यन्तं भवति इति अहं न जानामि। क्रमशः गच्छामः, यावद् भवति तावद् वयं पठामः। अहं क्रमशः एकैकं श्लोकं पाठयामि यथा पूर्वम् अहं वदामि, भवन्तः अनुवदन्तु, अनन्तरं विवरणं करोमि। अस्त्युत्तरस्यां दिशि देवतात्मा हिमालयो नाम नगाधिराजः पूर्वापरौ तोयनिधि वगाह्य स्थितः पृथिव्या इव मानदण्डः। पदविभागं वदामि। अस्ति उत्तरस्यां दिशि देवतात्मा हिमालयः नाम नगाधिराजः पूर्वापरौ तोयनिधि वगाह्य स्थितः पृथिव्याः इव मानदण्डः। उत्तरस्यां दिशि भारतस्य विषये चिन्तनं कुर्मः चेत् अस्माकं भारतदेशस्य उत्तरस्यां दिशि कश्चन नगाधिराजः अस्ति। नगः नाम पर्वतः। न गच्छति इति नगः, न गच्छति इति अगः अपि भवितुमर्हति। अगजाननपद्मार्कम् इत्यस्ति किल, तत्र अगजा इति शब्दः अस्ति। अगात् जाता, अगजा नाम पार्वती इत्यर्थः। अगः इति शब्दोऽपि अस्ति, नगः इति शब्दो अस्ति, पर्वतः इत्यर्थे। नगाधिराजः पर्वतानां राजा कश्चन अस्ति। कुत्र अस्ति इति चेत् उत्तरस्यां दिशि। किं नाम इति चेत् हिमालयः नाम। सः कीदृशः इति चेत् देवतात्मा। हिमालयः नाम नगाधिराजः अस्ति। अस्माकं गुरवः एतदपि वर्णितवन्तः सन्ति तेषाम् उपन्यासे। सामान्यतः पर्वतोऽपि कश्चन हिमालयनामकः इति कथ्यते। वस्तुतः पर्वतः नाम कः? शिलानां राशिः, शिलासङ्घातः इत्युच्यते किल, सः पर्वतः। किन्तु पर्वतः अस्ति, पर्वतस्य पत्नी अस्ति, पर्वतस्य पुत्री अस्ति, कथम् इति पृच्छति चेत् अभिमानी देवः इति कथ्यते। हिमालये पर्वतः अस्ति, तदभिमानी कश्चन देवः अस्ति, तस्य नाम हिमालयः। अतः हिमालयो नाम नगाधिराजः कश्चन अस्ति, तदभिमानी देवता अस्ति इत्यर्थः। अतः हिमालयः नाम कश्चन नगाधिराजः अस्ति, यः देवतात्मा। सः कीदृशः अस्ति इति चेत् हिमालयस्य व्याप्तिं कालिदासः वर्णयन् अस्ति। वयं केवलं भारतस्य मानचित्रं स्वीकृत्य पश्यामः चेत् एकत्र पूर्वसमुद्रः अस्ति, एकत्र पश्चिमसमुद्रः अस्ति। पूर्वसमुद्रः पश्चिमसमुद्रः, पूर्वापरौ तोयनिधि। तोयनिधिः नाम जलनिधिः नाम समुद्रः। एकत्र पूर्वसमुद्रः अस्ति, अन्यत्र पश्चिमसमुद्रः अस्ति। पूर्व अपर,
पूर्वापर समुद्रौ अवगाह्य अत्र कः शब्दः अस्ति पूर्वापरौ तोयनिधि वगाह्य इत्यस्ति वगाह्य इत्यत्र तु मूलशब्दः अवगाह्य अव इति उपसर्गः गाह धातुः लबन्तं रूपम् अवगाह्य इति रूपमस्ति केनचित् सूत्रेण अकारस्य लोपः भवति तर्हि अपिधानम् इति शब्दः अस्ति तत्र अपि इति उपसर्ग अनन्तरं धा धातुः अपिधानम् इति रूपं किन्तु तथापि अकारस्य लोपः भवति चेत् पिधानम् इति वयं शब्दं वदामः द्वारस्य पिधानं करोतु इति वदामः किल तत्र वस्तुतः पि केवलं श्रूयते वस्तुतः शब्दः अपिधानम् इत्यर्थः अ इति उपसर्गः भवति ज्ञातवती वा भगिनी संशयः अस्ति ज्ञातवती वा उपसर्गः धातुना युक्तः भवति तदनन्तरं लेबन्तस्य योजनं भवति न वा वयं जानीमः क्त्वा प्रत्ययस्य योगः यदा भवति किमपि न भवति त्वा भवति किन्तु लेबन्तस्य योगः भवति चेत् उपसर्गस्य योगः अस्ति चेत् लेबन्तप्रयोगः भवति गच्छति गम् धातुः त्वा प्रत्ययः चेत् गत्वा इति रूपं भवति आ इति उपसर्गं योजयामश्चेत् आगत्वा इति न भवति आगत्य इति भवति लेप् अभवत् एवमेव गाहते इति धातुः अस्ति गाहते गाह धातुः गाहते गाहेते गाहन्ते इति रूपाणि भवन्ति तत्र गाहते इति स्थाने तत्र किमस्ति अवगाहते अव उपसर्गस्य योजनं कुर्मः चेत् अवगाह्य इति रूपं भवति गाहित्वा अथवा अवगाह्य इति रूपं भवति अव इति उपसर्गः अवगाह्य इति यः शब्दः अस्ति तत्र अकारस्य लोपः भवति अतः इदानीम् अकारः न दृश्यते अत्र किमस्ति पूर्वापरौ तोयनिधि वगाह्य अकारस्य लोपः जातः अस्ति वगाह्य अर्थकथनसमये किं वक्तव्यं पूर्वापरौ समुद्रौ अवगाह्य तत्र निमज्य स्थितः अस्ति कः हिमालयः अस्ति कथं स्थितः अस्ति इति चेत् पृथिव्याः मानदण्डः इव किमपि एकं वस्तु अस्ति इति चिन्तयतु तद् वस्तु कियत् दीर्घमस्ति इति अस्माभिः मापनं करणीयं चेत् तत्पार्श्वे कश्चन मापनदण्डः मानदण्डः स्केल् अस्माभिः स्थापनीयं भवति तथैव सम्पूर्णा भूमिः कथमस्ति इति कदाचित् तस्य तुलना करणीया अथवा मापनं करणीयं चेत् पार्श्वे एकः मानदण्डः स्थापितः इव हिमालयः स्थापितः ब्रह्मणा इति अतः पृथिव्याः मानदण्डः इव हिमालयः स्थितः अस्ति सः कथमस्ति पूर्वापरौ तोयनिधि वगाह्य पूर्वसमुद्रं पश्चिमसमुद्रञ्च अवगाह्य हिमालयः पृथिव्याः मानदण्डः इव स्थितः अस्ति तात्पर्यं गृहीतम् एकवारं पठामः अस्त्युत्तरस्यां दिशि देवतात्मा हिमालयो नाम नगाधिराजः पूर्वापरौ तोयनिधि वगाह्य स्थितः पृथिव्या इव मानदण्डः ततः बहुभिः श्लोकैः हिमालयस्य वर्णनं कृतमस्ति कालिदासेन हिमालयवर्णनपरकाः सर्वेपि श्लोकाः परित्यक्ताः सन्ति इदानीं केवलं कथाभागं वयं प्रविशन्तः स्मः अग्रे समानसीं मेरुसखः पितॄणां कन्यां कुलस्य स्थितये स्थितिज्ञः मेनां मुनीनामपि माननीयाम् आत्मानुरूपां विधिनोपयेमे सः मानसीं मेरुसखः पितॄणां कन्यां कुलस्य स्थितये स्थितिज्ञः मेनां मुनीनाम् अपि माननीयाम् आत्मानुरूपां विधिना उपयेमे सः हिमालयः
काञ्चित् कन्यां परिणीतवान् उपयेमे सः परिणीतवान् काम् इति चेत् मेनां सः परिणीतवान् कीदृशः हिमालयः इति चेत् सः मेरुसखः हिमालयः पर्वतः अतः तस्य मित्रम् इति चेत् अन्यः कः भवितुमर्हति अन्यः पर्वतः एव अतः हिमालयः मेरुसखः मेरोः सखा मेरोः मित्रं हिमालयः मेरुसखः सः हिमालयः काञ्चित् कन्यां सा का कन्या इति चेत् पितॄणां मानसी कन्या पितरः ये सन्ति तेषां पितॄणां मानसपुत्री काचित् अस्ति पितॄणां मानसी कन्या मनसः जाता सा मानसी कन्या अस्ति तां सः उपयेमे परिणीतवान् किमर्थम् इति चेत् कुलस्य स्थितये स्वस्य कुलस्य वंशस्य स्थितिः भवेत् अग्रेपि वंशः रक्षितः भवेत् तदर्थं सः कुलस्य स्थितये सः स्थितिज्ञः स्थितिं जानाति मर्यादां जानाति इति व्याख्यानकारः लिखति तादृशः मर्यादाभिज्ञः हिमालयः मेरुसखः हिमालयः पितॄणां मानसीं कन्यां किं नाम तस्याः इति चेत् मेना इति नाम्नी या च मुनीनामपि माननीया सामान्या नास्ति सा तस्याः विषये ऋषयः अपि गौरवं प्रदर्शयन्ति अतः मुनीनामपि माननीयां सा सर्वाभिः दृष्टिभिः आत्मनः अनुरूपा अस्ति अनुरूपा नाम स्वस्य रूपस्य निमित्तं गुणानां निमित्तं सा अत्यन्तं योग्या अस्ति अतः आत्मानुरूपाम् एषः उपयेमे कथम् इति चेत् विधिना उपयेमे विधिप्रकारेण सः तां परिणीतवान् अस्ति तात्पर्यमेवमस्ति सः मेरुसखः स्थितिज्ञः हिमालयः स्वस्य कुलस्य स्थितये सः किं कृतवान् इति चेत् मुनीनामपि माननीयां मेनाम् आत्मानुरूपां मेनां विधिना उपयेमे विधिज्ञः मर्यादां जानाति कुलस्य मर्यादा कीदृशी तत्सर्वं सम्यक् जानाति विधिज्ञः मर्यादा अभिज्ञः सः स्थितिज्ञः तर्हि पठामः समानसीं मेरुसखः पितॄणां कन्यां कुलस्य स्थितये स्थितिज्ञः मेनां मुनीनामपि माननीयाम् आत्मानुरूपां विधिनोपयेमे अथावमानेन पितुः प्रयुक्ता दक्षस्य कन्या भवपूर्वपत्नी सती योगविसृष्टदेहा तां जन्मने शैलवधूं प्रपेदे अथ अवमानेन पितुः प्रयुक्ता दक्षस्य कन्या भवपूर्वपत्नी सती योगविसृष्टदेहा तां जन्मने शैलवधूं प्रपेदे पूर्वतनकथा वर्णिता अस्ति पिता अवमाननं कृतवान् इति कारणतः अथ पितुः अवमानेन प्रयुक्ता नाम तदर्थम् उद्युक्ता भूत्वा सा दक्षस्य कन्या दक्षस्य पुत्री दाक्षायणी या अस्ति सा भवपूर्वपत्नी भवस्य शङ्करस्य पूर्वतनी पत्नी सा भवपूर्वपत्नी या अस्ति सा सती तस्याः नाम तदा दाक्षायणी अन्यत् नाम सती सा सती योगविसृष्टदेहा सती सत्सप्तमी प्रयोगः इत्युच्यते तदर्थं पुनः सती इति सती योगविसृष्टदेहा सा सती योगविसृष्टदेहा सती
ಯೋಗೇನ ಪರಿತ್ಯಕ್ತ ದೇಹಾ ಭೂತ್ವಾ ಸಾ ಯೋಗ ವಿಸೃಷ್ಟ ದೇಹ ಸತಿ ಸಾ ಪುನಃ ಜನ್ಮ ಪ್ರಾಪ್ತುಂ ಜನ್ಮನೆ ಪುನರಪಿ ಜನ್ಮ ಪ್ರಾಪ್ತುಂ ಕುತ್ರ ಪ್ರಪೇದೆ ಕುತ್ರ ಪ್ರಾಪ್ತವತಿ ಇತಿ ಚೇತ್ ಶೈಲವಧೂಂ ಪ್ರಪೇದೆ ಶೈಲಸ್ಯ ವಧೂಃ ಪರ್ವತಸ್ಯ ಪತ್ನಿ ನಾಮ ಹಿಮಾಲಯಸ್ಯ ಪತ್ನಿ ಯಾ ಮೇನಾ ಅಸ್ತಿ ತಾಂ ಮೇನಾ ದೇವೀಂ ಸಾ ಪುನಃ ಪ್ರಾಪ್ತವತಿ. ಗೀತಾಯಾಃ ಚಿಂತನಮಸ್ತಿ ಕಿಲ ಆತ್ಮ ಏಕಸ್ಯ ಶರೀರಸ್ಯ ಅನಂತರಂ ಅನ್ಯಂ ಶರೀರಂ ಪ್ರವಿಶತಿ ಇತಿ. ಇದಾनीं पार्वत्याः आत्मा यः अस्ति पूर्वतनजन्मनि दाक्षायण्याः आत्मा तत्र शरीरम् अत्यजत् पुनः कुत्र गच्छामि इति चिन्तयन्नासीत् सः आत्मा. तदर्थं सा पुनः जन्म प्राप्तुं कुत्र प्रपेदे इति चेत् हिमालयस्य पत्नी. अतः एतां मेनां सा पुनः शैलवधूं प्रपेदे प्राप्तवती. अथ पितुः अवमानेन प्रयुक्ता दक्षस्य कन्या भवपूर्वपत्नी सती योगविसृष्टदेहा सती. योगेन सा तत्र शरीरं त्यक्तवती इत्यस्ति किल, सा योगेन स्वस्य शरीरम् अग्नौ त्यक्तवती. अतः योगविसृष्टदेहा सती सा पुनः जन्मने एतां शैलवधूं हिमालयस्य पत्नीं मेनां प्रपेदे प्राप्तवती. ज्ञाताः सर्वे शब्दाः ज्ञाताः वा? अथावमानेन पितुः प्रयुक्ता दक्षस्य कन्या भवपूर्वपत्नी सती सती योगविसृष्टदेहा तां जन्मने शैलवधूं प्रपेदे तां पार्वतीत्याभिजनेन नाम्ना बन्धुप्रियां बन्धुजनो जुहावा उमेति मात्रा तपसो निषिद्धा पश्चादुमाख्यां सुमुखी जगामा तां पार्वती इति आभिजनेन नाम्ना बन्धुप्रियां बन्धुजनः जुहाव. उमा उमा इति मात्रा तपसः निषिद्धा पश्चात् उमाख्यां सुमुखी जगाम. तस्याः नामद्वयं प्रसिद्धमस्ति. शङ्करस्य पत्नी का इति चेत् शङ्करी इति वदामः, शिवस्य पत्नी शिवानी इति वदामः, भवस्य पत्नी भवानी इति वदामः, तदस्ति एव. किन्तु विशिष्य नामद्वयं प्रसिद्धमस्ति. पार्वती परमेश्वरौ इति वदामः, उमामहेश्वरौ इति वदामः. पार्वती इति उमा इति नामद्वयं प्रसिद्धमस्ति विशिष्य. कथं तद् नामद्वयम् आगतम् इति चेत् वदति कालिदासः, तां पार्वती इति आभिजनेन नाम्ना. पार्वती इति यत् नाम अस्ति तत् आभिजनं नाम. अभिजनशब्दः अस्ति. अभिजनशब्दस्य अर्थद्वयं. यत्र पूर्वजैः वासः कृतः अस्ति तद्स्थानमपि अभिजनम् इति कथ्यते. इदानीं अन्यत्र कुत्रचित् गच्छामि, अहं शृङ्गेरी अभिजनः इति वदामि. पूर्वजाः यत्र वासं कृतवन्तः तस्य स्थानस्य नाम यदुच्यते अभिजनः नाम पूर्वजाः यत्र आसन् तद् नाम अपि उच्यते. द्वितीयं पूर्वजानां कारणतः यद् नाम आगतं भवति, अभिजनकारणात् यद् नाम आगतं भवति आभिजनं नाम भवति. पार्वत्याः पूर्वजः नाम पिता कः इति चेत् पर्वतः अस्ति. पर्वतस्य कारणात् एतस्याः पार्वती इति नाम. पर्वतस्य अपत्यं स्त्री, एषा पार्वती. कस्य पुत्री सा? पर्वतस्य पुत्री अस्ति, पर्वतराजस्य पुत्री अस्ति. अतः पर्वतस्य पुत्री इति कारणतः पार्वती इति तस्याः नाम. किन्निमित्तं तद् नाम इति चेत् आभिजनं नाम. अभिजनकारणात् आगतं नाम अस्ति पार्वती इति नाम. अतः सा पार्वती या अस्ति सा
पार्वती इति नाम्ना, एषा सती अस्ति किल, सा पार्वती इति नाम्ना तां बन्धुजनः जुहाव, आहूतवान्. बन्धुजनः नाम जनः इत्यनेन समूह एकवचन. बान्धवाः सर्वेपि तां पार्वती पार्वती इति आहूतवन्तः. कीदृशीं ताम् इति चेत् बन्धुप्रियां. सर्वेषु बन्धुषु पार्वत्याः अत्यन्तं स्नेहः आसीत्. अतः सा पार्वती बन्धुप्रिया अस्ति. बन्धुप्रियां सर्वेपि बान्धवाः किमिति आहूतवन्तः? पार्वती पार्वती इति नाम्ना आहूतवन्तः. तच्च किं नाम इति चेत् आभिजनं नाम. अतः आभिजनेन नाम्ना सर्वेपि बान्धवाः तां पार्वती पार्वती इति आहूतवन्तः. तस्याः अन्यदपि नाम अस्ति. किमिति? उमा इत्यस्ति. किमर्थम् उमा इति चेत् वस्तुतः तत्र अक्षरद्वयमस्ति, शब्दद्वयमस्ति. उ मा इति शब्दमस्ति. उ शब्दस्य वस्तुतः सम्बोधनम् उ इति एकम् अव्ययम्. सम्बोधनेपि भवति, वितर्के इति भवति. पार्वती पुत्री ज्येष्ठा अभवत्, विवाहं करोमि इति माता चिन्तयन्ती अस्ति. सा अहं तपः आचरामि इति प्रस्थितवती. तदा माता ताम् आहूतवती, सम्बोधनं कृतवती. उ उ इत्यस्य अर्थः कः? सम्बोधनम् उ. अनन्तरं पृष्टवती, कुत्र गच्छति इति पृष्टवती. सा उक्तवती, तपसे गच्छामि इति. न, तपसः मा गच्छतु, तपः न करोतु इति निषिद्धवती सा. मात्रा तपसे सा निषिद्धा अभवत्, तपसः निषिद्धा अभवत्. वयं निषेधं कुर्मः चेत् कस्य शब्दस्य प्रयोगं कुर्मः? मा मा इति वदामः. मास्तु मास्तु इति वयं वदामः किल. मा अस्तु मास्तु इति वदामः. न करोतु इत्यर्थे मा करोतु, मा ताडय इति वदामः किल. निषेधकथनसमये मा इत्यस्य प्रयोगं कुर्मः. अतः यदा सा तपसे प्रस्थिता आसीत् तदा तपसः माता तां निषिद्धवती. उ मा इत्युक्तवती. उ इति सम्बोधनं कृत्वा मा मा गच्छतु इति उक्तवती. तस्मात् कारणात् उ मा इति मात्रा तपसः निषिद्धा. कस्मात् निषिद्धा सा इति चेत् तपसः सकाशात् निषिद्धा. तपः न करोतु इति निषेधं कृतवती. तपसः निषिद्धा इति कृत्वा पश्चात् उमाख्यां सुमुखी जगाम. माता ताम् उक्तवती इति कारणतः उमा इत्युक्तवती. तदनन्तरं सर्वेपि तत् श्रुत्वा उमा उमा इति नाम्ना एव तस्य आह्वानं कृतवन्तः. अतः अनन्तरं पश्चात् उमाख्याम्, उमा इति नाम तत् नाम सा सुमुखी सुन्दरी पार्वती जगाम प्राप्तवती. गतवर्षे रघुवंशस्य अध्ययनं कृतम् अस्माभिः. स्मरणे अस्ति वा? रघुः इति नाम किमर्थम् आगतम् इति चेत् स्मरन्ति वा? दिलीपः स्वपुत्रस्य रघुः इति नाम किमर्थं कृतवान् इति चेत् कालिदासः लिखति, सः सम्यक् व्याकरणं जानाति स्म. तत्र सः लघु लघिगतौ इति धातुः अस्ति. धातोः अर्थं मनसि निधाय सः शत्रूणाम् अन्तं यायात् इति मनसि निधाय लघुः इति नामकरणं कृतवान्. लकारस्य रकारादेशः भवति, अतः रघुः इति तस्य नाम. अतः रघुवंशमहाकाव्येऽपि कालिदासः रघु इति नाम किमर्थम् इति व्युत्पत्तिं दर्शितवान् अस्ति. तथैव अस्मिन् काव्ये उमा इति नाम किमर्थम् इति दर्शितवान् अस्ति. उमेति मात्रा तपसो निषिद्धा पश्चात् उमाख्यां सुमुखी जगाम. तर्हि तां पार्वतीत्याभिजनेन नाम्ना बन्धुप्रियां बन्धुजनो जुहाव. उमेति मात्रा तपसो निषिद्धा पश्चादुमाख्यां सुमुखी जगाम. उमाख्या, आख्या नाम नाम. पश्चात् अनन्तरकाले उमा इति नाम सा प्राप्तवती, जगाम प्राप्तवती इत्यर्थः. अग्रे
ತಾಂ ನಾರದಃ ಕಾಮಚರಃ ಕದಾಚಿತ್ ಕನ್ಯಾಂ ಕಿಲ ಪ್ರೇಕ್ಷ್ಯ ಪಿತುಃ ಸಮೀಪೆ ಸಮಾಧಿದೇಶೈಕವಧೂಂ ಭವಿತ್ರೀಂ ಪ್ರೇಮ್ಣಾ ಶರೀರಾರ್ಥಹರಾಂ ಹರಸ್ಯ ತಾಂ ನಾರದಃ ಕಾಮಚರಃ ಕದಾಚಿತ್ ಕನ್ಯಾಂ ಕಿಲ ಪ್ರೇಕ್ಷ್ಯ ಪಿತುಃ ಸಮೀಪೆ ಸಮಾಧಿದೇಶ ಏಕವಧೂಂ ಭವಿತ್ರೀಂ ಪ್ರೇಮ್ಣಾ ಶರೀರಾರ್ಧಹರಾಂ ಹರಸ್ಯ. ಕದಾಚಿತ್ ಸಾ ಪಾರ್ವತಿ ಪಿತುಃ ಸಮೀಪೆ ಆಸೀತ್. ಪಿತುಃ ಸಮೀಪೆ ಪ್ರೇಕ್ಷ್ಯ ಇತ್ಯಸ್ತಿ ಕಿಲ. ಪಿತುಃ ಸಮೀಪೆ ಸ್ಥಿತವತೀಂ ಪಾರ್ವತೀಂ ದೃಷ್ಟ್ವಾ ಕಃ ಇತಿ ಚೇತ್ ನಾರದಃ. ಸಹ ನಾರದಃ कीदृशः कामचरः. यत्र इच्छा भवति तत्र सञ्चरितुं शक्नोति. सः यदा इच्छति तदा यत्र कुत्रापि स्वर्गलोकं वा ब्रह्मलोकं वा यत्र कुत्रापि गन्तुं शक्नोति. कामचरः सः. कामचरः नारदः कदाचित् पितुः समीपे स्थितां तां कन्यां प्रेक्ष्य वीक्ष्य दृष्ट्वा सः नारदः. सः दृष्टवान्. नारदः कीदृशः इति चेत् सः त्रिकालज्ञः. भूतभविष्यद्वर्तमानकालान् सः जानाति. यदा सः एतां दृष्टवान् झटिति सः ज्ञातवान् एषा एव भवपूर्वपत्नी इति सः ज्ञातवान्. तथैव अग्रे एषा शिवं परिणेष्यति इत्यपि ज्ञातवान्. अतः सः किमुक्तवान् इति चेत् ताम् एकवधूं शिवहरस्य शरीरार्धहरां भवित्रीं समाधिदेश. एषा उमाया अस्ति. सा निश्चयेन अग्रे एकवधूः भविष्यति. शङ्करस्य एकवधूः नाम अन्या पत्नी न भविष्यति. तस्य एका एव वधूः यस्य सः. अतः एकवधूः भविष्यति. न केवलं तावत् शरीरार्धहरां हरस्य. एषा अनन्तरं किं करिष्यति इति चेत् शङ्करस्य अर्धभागं स्वयम् अपहरति. इत्युक्ते पार्वतीपरमेश्वरयोः तादृशं दाम्पत्यम्. अत एव वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये अस्ति किल. सर्वदा अभिन्नौ तौ. अतः शङ्करस्य अर्धभागं एषा हरिष्यति. अतः हरस्य शरीरार्धहरा तद् केन कारणेन इति चेत् प्रेम्णा. तत् पीडां कर्तुम् अर्धशरीरम् अपहृतवती इति नास्ति. प्रेम्णा शरीरार्धहरां भवित्रीं नाम अग्रे भविष्यति. तादृशीं भवित्रीम् एतां सः समादिदेश. नारदः आदिष्टवान् नाम आदेशं कृतवान्. इत्युक्ते किम् अग्रे एषा भविष्यति इति सः उक्तवान्. अग्रे निश्चयेन एषा शङ्करं परिणेष्यति. तस्य अर्धाङ्गिनी भविष्यति इति नारदः उक्तवान्. अतः अन्वयः तां कन्यां पितुः समीपे स्थितां तां कन्यां कदाचित् कामचरः नारदः हरस्य शरीरार्धहरां एकवधूं भवित्रीं प्रेम्णा पुरमयोजनीयं समाधिदेश. एवं सः आदेशं कृतवान्. ज्ञाताः सर्वे शब्दाः पठामः. तां नारदः कामचरः कदाचित् कन्यां किल प्रेक्ष्य पितुः समीपे समाधिदेशैकवधूं भवित्रीं प्रेम्णा शरीरार्धहरां हरस्य अयाचितारं न हि देवदेवम् अद्रिस्सुतां ग्राहयितुं शशाका अभ्यर्थनाभङ्गभयेन साधुः माध्यस्थ्यमिष्टेऽप्यवलम्बतेऽर्थे. अत्र एकः मुद्रणदोषः जातः अस्ति क्षन्तव्यं. माध्यस्थ इत्यस्ति किल. तद् माध्यस्थ्य थकारः अनन्तरं यकारोपि आवश्यकः. माध्यस्थ्य इति भवेत्. माध्यस्थ न
माध्यस्थ्य इति भवेत्। अत्र पूर्वतनपद्ये किमुक्तमस्ति इति चेत् पार्वतीं दृष्ट्वा नारदः निर्णयं श्रावितवान्। किमिति चेत् एषा अग्रे शङ्करं परिणेष्यति, तस्य पत्नी भविष्यति इति उक्तवान् इति। तदा झटिति हिमालयः गत्वा शङ्करम् अन्विष्य तस्मै पुत्रीं दत्तवान् वा इति पृच्छति चेत् न दत्तवान्। अयाचितारं न हि देवदेवम् अद्रिः सुतां ग्राहयितुं शशाक। अद्रिः गत्वा सुतां ग्राहयितुं, ईश्वरः यथा गृह्णाति तथा कर्तुं ग्राहयितुं सः न शक्तः। किमर्थमिति चेत् अयाचितारं, सर्वदापि कन्या कदा दातव्या इति चेत् वरपक्षीयाः याचनां कुर्युः। कन्यादानम् अपेक्षिता कन्या इति याचनां कुर्युः। भवतां कन्या अस्ति, वयम् इच्छामः इति अपेक्षां कुर्युः। एवम् आगत्य अपेक्षां करोति चेत्, याचनां करोति चेत् तदा एषः दातुम् उद्युक्तः भवति। शङ्करः अद्यपर्यन्तं न याचितवान्, अतः अयाचितारं देवदेवं शङ्करम् एषः ग्राहयितुं न शक्तवान्। किमर्थमिति चेत् कालिदासः लिखति अभ्यर्थनाभङ्गभयेन। यदि अहमेव गत्वा मम पुत्रीं पार्वतीं भवान् परिणयतु इति पृच्छामि चेत् सः मास्तु इति वदति चेत् अभ्यर्थनायाः भङ्गः भवति चेत्, अतः अभ्यर्थनाभङ्गभयेन, प्रार्थनायाः भङ्गः कदाचित् भवेत् इति भीत्या। इत्युक्ते मया पृष्टं चेत् सः अङ्गीकुर्यादेव, 100% अस्ति चेत् सः पृच्छत्येव। तदापि किञ्चित् 1% संशयः कदाचित्, सः सामान्यः वा शङ्करः इत्युक्ते सः जगतः पिता, तादृशः शङ्करः अस्ति, सः मम हिमालयस्य पुत्रीं, पर्वतराशि हिमालय इत्युक्तवान् किल, तादृशस्य मम पुत्रीं शङ्करः गृह्णीयात् वा कदाचित् न इति वदति चेत् अभ्यर्थनाभङ्गभयं भवति। तस्मात् कारणात् अभ्यर्थनाभङ्गभयेन सः पुत्रीं शङ्करं ग्राहयितुं न शशाक, न शक्तवान्। अयाचितारं देवदेवम् अद्रिः नाम हिमालयः सुतां ग्राहयितुं न शशाक। किमर्थमिति चेत् अभ्यर्थनाभङ्गभयेन। एषः हिमालयः कीदृशः चेत् साधुः हिमालयः अभ्यर्थनाभङ्गभयेन एवं कर्तुं न शशाक। अतः कालिदासः एकं प्रसिद्धं वाक्यं तत्र योजयति माध्यस्थ्यमिष्टेऽपि अवलम्भतेऽर्थे। यः साधुः अस्ति, सत्पुरुषः अस्ति, सः इष्टेऽपि अर्थे किमपि प्रयोजनम् इष्टमस्ति चेदपि झटिति स्वयमेव प्रवृत्तः न भवति, तदर्थं कञ्चित् मध्यस्थं सः प्रेषयति। मीडियेटर् इति वदन्ति किल, मध्यस्थम् एकं जनं सः अवलम्बते। मध्यस्थस्य भावः माध्यस्थ्यं, सः माध्यस्थ्यं कश्चन जनः अवलम्बते। यद्यपि इष्टमस्ति मम पुत्रम् एषः परिणयतु, मम पुत्रीम् एषः परिणयतु, तस्य इच्छा अस्ति। इच्छा अस्ति चेदपि कदाचित् अहं पृच्छामि चेत् सः नङ्गीकुर्यात् इति भीत्या सः किं कृतवान्, मध्यस्थान् प्रेषयितुम् इष्टवान्। मध्यस्थः नाम यः पक्षद्वयमपि सम्यक् जानाति, द्वयोरपि हितं कल्पयति, तादृशः मध्यस्थः अपेक्षितः। अतः माध्यस्थ्यं सः इच्छति। तस्मात् कारणात् हिमालयः किं कृतवान् इति चेत् स्वयमेव गत्वा न दत्तवान्। अतः अयाचितारं देवदेवम् अद्रिः सुतां ग्राहयितुं न शशाक। किमर्थमिति चेत् अभ्यर्थनाभङ्गभयेन। अतः कालिदासः वदति साधुः जनः इष्टेऽपि अर्थे, प्रयोजनम् इष्टमस्ति चेदपि तस्मिन्नपि अर्थे, इष्टेऽपि अर्थे माध्यस्थ्यम् अवलम्बते, मध्यस्थभावं सः अवलम्बते। इत्युक्ते कदाचित् सः न इति वदति चेत् डैरेक्ट् मां न उक्तवान् किल, मुखे प्रहृतमिव उक्तं न भवति किल, न इति अन्यद्वारा वार्तां प्रेषितवान्। इदानीं मां कश्चन साक्षात् ताडयति इत्यपेक्षया अहं यं जनं प्रेषितवान् तं ताडयति चेत् चिन्ता नास्ति खलु। अतः मध्यस्थस्य तावती वेदना, स्वस्य तावती वेदना न भवति, मध्यस्थस्य भवति।
अतः न इति उक्तं चेदपि तावत् दुःखं न भवति। अतः एतादृशेषु अर्थेषु सर्वदापि साधुः जनः मध्यस्थस्य साहाय्यम् अपेक्षते, माध्यस्थ्यम् इच्छति साधुः जनः। तस्मात् कारणात् सः स्वयमेव गत्वा पुत्रीं न दत्तवान्। अयाचितारं न हि देवदेवम् अद्रिस्सुतां ग्राहयितुं शशाक अभ्यर्थनाभङ्गभयेन साधुः माध्यस्थ्यमिष्टेऽप्यवलम्बतेऽर्थे। अग्रे सप्तमश्लोकः अत्र अस्ति। यदैव पूर्वे जनने शरीरं सादक्षरोषात् सुदति ससर्ज तदा प्रभृत्येव विमुक्तसङ्गः पतिः पशूनाम् अपरिग्रहो भूत्। यदा एव पूर्वे जनने शरीरं सा दक्षरोषात् सुदति ससर्ज तदा प्रभृति एव विमुक्तसङ्गः पतिः पशूनाम् अपरिग्रहः अभूत्। पूर्वतने जन्मनि, जनने इत्यस्ति किल, जनने इत्यस्य जन्मनि इत्यर्थः। पूर्वे जनने नाम पूर्वतने जन्मनि यदा सा सुदती सती, दाक्षायिणी कीदृशी सा इति चेत् सुदती, एक सुन्दरशब्दः, शोभनाः दन्ताः यस्याः सा सुदती इति रूपम्। यस्याः दन्ताः अतीव सुन्दराः भवन्ति सा उच्यते सुदती इत्युच्यते। शोभनाः दन्ताः यस्याः सा सुदती, सा पार्वती तादृशी आसीत् इति दाक्षायिणी। अतः दक्षस्य रोषात् यदा एव सा सुदती सती स्वशरीरं ससर्ज नाम विसृष्टवती, त्यक्तवती, तदा प्रभृति एव, तदा आरभ्य एव एषः शङ्करः विमुक्तसङ्गः भूत्वा, कस्यापि सङ्गः मास्तु इति सर्वमपि सङ्गं परित्यज्य, सर्वसङ्गपरित्यागी इति उच्यते किल, तथा भूत्वा विमुक्तसङ्गः भूत्वा सः पशूनां पतिः शङ्करः अपरिग्रहः अभूत्। न विद्यते परिग्रहः, परिग्रहः पत्नी, न विद्यते परिग्रहः यस्य सः अपरिग्रहः इत्युक्ते पुनः द्वितीयां परिणेतुं सः न उद्युक्तः। स्वस्य पत्नी सुदती सा सती यज्ञे शरीरं विसृष्टवती इति ज्ञात्वा सः विमुक्तसङ्गः भूत्वा पुनः कामपि न परिणीतवानेव, अपरिग्रहः भूत्वा सः स्थितः। अन्वयः एवं वक्तव्यः, यदा एव पूर्वे जनने, पूर्वतने जन्मनि सा सुदती सती दाक्षायणी दक्षस्य रोषात्, पितुः दक्षप्रजापतेः कोपस्य कारणात् शरीरं ससर्ज, स्वकीयं शरीरं विसृष्टवती, त्यक्तवती, तदा प्रभृति एव, तदा आरभ्य एव सः पशूनां पतिः, शङ्करस्य अन्यतनाम पशुपतिः, विभागः कृतः अस्ति। पशूनां पतिः शङ्करः विमुक्तसङ्गः भूत्वा अपरिग्रहः अभूत्, अन्यां पत्नीं न जग्राह, अपरिग्रहः एव सः अभूत्। सर्वे शब्दाः ज्ञाताः वा? यदैव पूर्वे जनने शरीरं सादक्षरोषात् सुदती ससर्ज तदा प्रभृत्येव विमुक्तसङ्गः पतिः पशूनाम् अपरिग्रहो भूत्।
ಸಕೃತ್ತಿವಾಸಾಸ್ತಪಸೇ ಯತಾತ್ಮಾ ಗಂಗಾ ಪ್ರಪಾತೋಕ್ಷಿತ ದೇವದಾರು ಪ್ರಸ್ಥಂ ಹಿಮಾದ್ರೇರ್ಮೃಗನಾಭಿಗಂಧಿ ಕಿಂಚಿತ್ ಕ್ವಣತ್ ಕಿನ್ನರ ಮಧ್ಯುವಾಸ ಸಹ ಕೃತ್ತಿವಾಸಾಃ ತಪಸೇ ಯತಾತ್ಮ ಗಂಗಾಪ್ರಪಾತೋಕ್ಷಿತ ದೇವದಾರು ಪ್ರಸ್ಥಂ ಹಿಮಾದ್ರೇಃ ಮೃಗನಾಭಿಗಂಧಿ ಕಿಂಚಿತ್ ಕ್ವಣತ್ ಕಿನ್ನರಂ ಅಧ್ಯುವಾಸ. ಪೂರ್ವತನ ಪದ್ಯ ಉಕ್ತಮಸ್ತಿ ಶಂಕರಃ ಸರ್ವಸಂಗಪರಿತ್ಯಾಗಿ ಅಭವತ್ ವಿಮುಕ್ತಸಂಗಃ. ವಿಮುಕ್ತಸಂಗಃ ಭೂತ್ವಾ ಕುತ್ರ ಗತವಾನ್ ಕಿಂ ಕೃತವಾನ್ ಇತಿ ಚೇತ್ ಸಹ ಹಿಮಾದ್ರೇಃ ಪ್ರಸ್ಥಂ ಅಧ್ಯುವಾಸ. ಹಿಮಾಚಲಸ್ಯ ಹಿಮಾಲಯಸ್ಯ ಪ್ರಸ್ಥಭೂಮಿಂ ಸಾನುಪ್ರದೇಶಂ ಗತ್ವಾ ಸಹ ತತ್ರ ಸ್ಥಿತವಾನ್. ನಾಮ ಸಹ ತಪಃ ಆಚರಾಮಿ ಇತಿ ನಿಶ್ಚಿತವಾನ್. ತಪಃ ಕರ್ತುಂ ಕುತ್ರ ಗಂತವ್ಯಂ ಸಹ ಚಿಂತಿತವಾನ್ ಹಿಮಾಲಯಮೇವ ಗಚ್ಚಾಮಿ ಇತಿ ನಿರ್ಣಯಂ ಕೃತವಾನ್. ಅತಃ ಸಹ ಹಿಮಾದ್ರೇಃ ಪ್ರಸ್ಥಂ ಅಧ್ಯುವಾಸ ತತ್ರ ಗತ್ವಾ ವಾಸಂ ಕೃತವಾನ್. ಕಃ ಇತಿ ಚೇತ್ ಸಹ ಕೃತ್ತಿವಾಸಾಃ. ಕೃತ್ತಿಃ ಏವ ಯಸ್ಯ ವಾಸಃ. ಕೃತ್ತಿಃ ನಾಮ ಚರ್ಮ. ಈಶ್ವರಸ್ಯ ವಸ್ತ್ರಂ ಕಿಮಿತಿ ಚೇತ್ ಚರ್ಮಾಂಬರಧರಃ. ಕದಾಚಿತ್ ತದಪಿ ನ ದಿಗಂಬರಃ ಇತಿ ಕಥ್ಯತೆ. ಕದಾಚಿತ್ ಚರ್ಮಾಂಬರಧರಃ ಅಸ್ತಿ ಸಹ. ಅತಃ ಕೃತ್ತಿವಾಸಾಃ ಇತ್ಯಸ್ಯ ಅರ್ಥಃ ಚರ್ಮಾಂಬರಃ ಅಥವಾ ಚರ್ಮಾಂಬರಧರಃ ತಾದೃಶಃ ಕೃತ್ತಿವಾಸಾಃ. ತಥೈವ ಸಹ ಯತಾತ್ಮಾ. ಯತಂ ನಿಯತಂ ಆತ್ಮ ನಾಮ ಚಿತ್ತಂ ಇತ್ಯರ್ಥಃ. ಯಸ್ಯ ಮನೋನಿಗ್ರಹಃ ಅಸ್ತಿ ತಾದೃಶಃ ಯತಾತ್ಮ ಸಹ ಶಂಕರಃ. ಇತ್ಯುಕ್ತೆ ನಿಯತೇಂದ್ರಿಯಃ ನಿಯತಚಿತ್ತಃ ಸಹ ಶಂಕರಃ. ಹಿಮಾದ್ರೇಃ ಪ್ರಸ್ಥಂ ಅಧ್ಯುವಾಸ. ಹಿಮಾದ್ರೇಃ ಪ್ರಸ್ಥಂ ಗತ್ವಾ ತತ್ರ ವಾಸಂ ಕೃತವಾನ್. ಕುತ್ರ ಹಿಮಾದ್ರೇಃ ಪ್ರಸ್ಥಃ ಕೀದೃಶಃ ಅಸ್ತಿ ಇತಿ ಚೇತ್ ತಸ್ಯ ಕಾನಿಚಿತ್ ವಿಶೇಷಣಾನಿ ಸಂತಿ. ಏಕಂತೋ ಗಂಗಾಪ್ರಪಾತೋಕ್ಷಿತ ದೇವದಾರು. ಗಂಗಾಯಾಃ ಪ್ರಪಾತಃ ಏಕತ್ರ ಅಸ್ತಿ. ತೇನ ಪುರತಃ ವಿದ್ಯಮಾನಾಃ ದೇವದಾರು ವೃಕ್ಷಾಃ ये सन्ति ते सर्वेपि उक्षिताः भवन्ति नाम अभिषिक्ताः भवन्ति. इत्युक्ते देवदारुवृक्षाः सन्ति. देवदारुवृक्षाणाम् उपरि गङ्गाप्रपातः गङ्गायाः जलकणाः सर्वदा निपतन्ति. इत्युक्ते अत्यन्तं पवित्रं स्थानम् इत्यर्थः. अतः गङ्गाप्रपातोक्षितदेवदारु नपुंसकलिङ्गशब्द. देवदारुः इति नास्ति. गङ्गाप्रपातोक्षितदेवदारु हिमाद्रेः प्रस्थं. तस्य अन्यदपि विशेषणमस्ति. किमिति चेत् मृगनाभिगन्धि प्रस्थं. तत्र मृगाः सञ्चरन्ति. मृगाः नाम तत्र येषां मृगाणां नाभितः सुगन्धः बहिरायाति. किं पुनुगु इति उच्यते. तादृशः प्राणी यस्य प्राणिनः नाभेः सकाशात् सुगन्धः निस्सरति. तादृश मृगनाभेः गन्धः यत्र अस्ति तादृशं प्रस्थम्. अतः मृगनाभिगन्धि प्रस्थम्. अन्यदपि एकं विशेषणमस्ति. किञ्चित् क्वणत् किन्नरमध्युवास. किञ्चित् क्वणत् किन्नरं. तत्र किन्नराः सर्वदापि क्वणनं कुर्वन्तः भवन्ति. क्वणनं नाम वीणावादनस्य शब्दः तस्य क्वणनम् इत्यस्ति. इदानीं भवन्तः गीतवन्तः किल. श्वासे श्वासे रोमसु धमनिषु संस्कृतवीणा क्वणनम् इति गीतवन्तः किल. वीणायाः क्वणनं तस्य क्वणनम् इत्युच्यते. किन्नराः ये सन्ति तत्रापि आगत्य किञ्चित् क्वणनं कुर्वन्ति. यदि ते क्वणनं विना आर्केस्ट्रा कुर्वन्ति चेत् शङ्करः तत्र तपः कर्तुं न शक्नोति. अत एव कालिदासः लिखति किञ्चित् क्वणत् इति लिखन्नस्ति. किञ्चित् क्वणत् किन्नरं. यत्र किन्नराः किञ्चिदेव क्वणनं कुर्वन्तः सन्ति तादृशं हिमाद्रेः प्रस्थं सः अध्युवास.
ಕಿಂಚಿತ್ ಕ್ವಣತ್ ಕಿನ್ನರಂ ಹಿಮಾದ್ರೇಃ ಪ್ರಸ್ಥಂ ಅಧ್ಯುವಾಸ. ಅತಃ ಅನ್ವಯಃ ಏವಂ ವಕ್ತವ್ಯಃ. ಸಹ ಯತಾತ್ಮಾ ಕೃತ್ತಿವಾಸಾಃ ಶಂಕರಃ ತಪಸೇ ನಾಮ ತಪಃ ಕರ್ತುಂ ಇತ್ಯರ್ಥಃ. ತಪಸೇ ಗಂಗಾಪ್ರಪಾತೋಕ್ಷಿತ ದೇವದಾರು ಮೃಗನಾಭಿಗಂಧಿ ಕಿಂಚಿತ್ ಕ್ವಣತ್ ಕಿನ್ನರಂ ಹಿಮಾದ್ರೇಃ ಪ್ರಸ್ಥಂ ಅಧ್ಯುವಾಸ. ಹಿಮಾದ್ರೇಃ ಸಾನುಪ್ರದೇಶಂ ಸಹ ಗತವಾನ್ ತತ್ರ ವಾಸಂ ಕೃತವಾನ್. ಅಧಿ ಉವಾಸ, ಅಧಿ ಉಪಸರ್ಗ ಅಸ್ತಿ ಅತಃ ದ್ವಿತೀಯ ವಿಭಕ್ತಿ ಭವತಿ ಅಧ್ಯುವಾಸ. नो चेत् तत्र तस्मिन् वासं कृतवान् इति वक्तव्यम्. इदानीं तद् प्रस्थं सः अध्युवास इति रूपमस्ति. प्रस्थम् अध्युवास. सर्वे शब्दाः ज्ञाताः वा? पृच्छतु. तत्र गङ्गायाः प्रपातः अस्ति एकत्र. गङ्गायाः प्रवाहः उपरिष्टात् अधः पतति, प्रपातः इति कथ्यते. तेन जलबिन्दवः बहिरागच्छन्ति किल, ते कुत्र निपतन्ति इति चेत् देवदारुवृक्षाणाम् उपरि निपतन्ति. अतः देवदारुवृक्षाः सर्वेपि गङ्गाप्रपातेन उक्षिताः. प्रोक्षितं प्रोक्षणम् इति शब्दः श्रुतः किल, प्रोक्षणं कृत्वा इति, एवं प्रोक्षिताः भवन्ति. देवदारुवृक्षाः गङ्गाजलेन प्रोक्षिताः भवन्ति. एतादृशस्थानं यदस्ति तत् गङ्गाप्रपातोक्षितदेवदारु प्रस्थम् अध्युवास. पठामः. सकृत्तिवासास्तपसे यतात्मा गङ्गाप्रपातोक्षितदेवदारु प्रस्थं हिमाद्रेर्मृगनाभिगन्धि किंचित् क्वणत् किन्नरमध्युवास. कृत्तिवासाः इति एकवचनं. सकारान्त शब्दः महत् तपः यस्य सः महातपाः इति भवति. तद्वदेव कृत्तिः वासः यस्य सः कृत्तिवासाः इति भवति. कृत्तिवासाः. अग्रे तत्राग्निमाधाय समिद्धं स्वमेव मूर्त्यन्तरमष्टमूर्ति स्वयं विधाता तपसः फलानां केनापि कामेन तपश्चचार. तत्र अग्निम् आधाय समिद्धं स्वं एव मूर्त्यन्तरम् अष्टमूर्तिः स्वयं विधाता तपसः फलानां केनापि कामेन तपः चचार. तपः करोमि इति चिन्तयित्वा शिवः कुत्र गतवान्? हिमालयं गतवान्. गङ्गाप्रपातः अस्ति, देवदारुवृक्षाः सन्ति, तत्र तपः कर्तुम् आरब्धवान्. शैत्यं भवति इति कारणतः न, सः अग्निं ज्वालितवान्. किमर्थमिति चेत् अग्निम् आधाय तपः कर्तुं तदर्थमेव सः तस्मिन् समिद्धम् अग्निम् आधाय अग्निं प्रतिष्ठापितवान्. अग्निं प्रतिष्ठाप्य इत्यर्थः. यश्च अग्निः समिद्भिः समिद्धः अस्ति. समिधः काष्ठादिकं, तैः सह समिद्धः उद्दीप्तम् इत्यर्थः. अग्निभिः इत्युक्ते काष्ठानाम् उपयोगेन ज्वालितम् इत्यर्थः. समिद्धम् अग्निं सह तत्र निधाय नाम प्रतिष्ठाप्य, अग्नेः प्रतिष्ठापनं कृत्वा सः तत्र स्वयमेव मूर्त्यन्तरं सः किं कृतवान् इति चेत् अन्यां मूर्तिं कल्पयित्वा स्वस्य. किन्तु शङ्करः कथं मूर्त्यन्तरं कल्पयति? शङ्करस्य नाम अस्ति अष्टमूर्तिः इति नाम अस्ति. अभिज्ञानशाकुन्तलस्य प्रथमं पद्यं स्मरन्ति वा केऽपि?
ಯಾ ಸೃಷ್ಟಿಸ್ರಷ್ಟುರಾದ್ಯಾ ವಹತಿ ವಿಧಿಹುತಂ ಯಾ ಹವಿರ್ಯಾ ಚ ಹೋತ್ರಿ ಯೇ ದ್ವೇ ಕಾಲಂ ವಿಧತ್ತಃ ಶ್ರುತಿವಿಷಯಗುಣಾ ಯಾ ಸ್ಥಿತಾ ವ್ಯಾಪ್ಯ ವಿಶ್ವಂ. ಏವಂ ಶಂಕರಸ್ಯ ಅಷ್ಟಮೂರ್ತಯಃ ಸಂತಿ. ತತ್ರ ಪಂಚಮಹಾಭೂತಾನಿ ಸೂರ್ಯಃ ಚಂದ್ರಃ ಅನಂತರಂ ಯಜಮಾನಃ ಯಃ ಹವನಂ ಕರೋತಿ. ಏವಂ ಅಷ್ಟಮೂರ್ತಯಃ ಶಂಕರಸ್ಯ ಅಷ್ಟಮೂರ್ತಯಃ ಸಂತಿ. ಸ್ವಯಂ ಶಂಕರಃ ಯಸ್ಯ ಅಷ್ಟಮೂರ್ತಯಃ ಸಂತಿ ಸಹ ಇದಾनीं ಸ್ವಯಂ ಮೂರ್ತ್ಯಂತರಂ ತತ್ರ ಪ್ರತಿಷ್ಠಾಪ್ಯ, ಇತ್ಯುಕ್ತೆ ಮೂರ್ತ್ಯಂತರರೂಪೇಣ ಅಗ್ನಿಂ ತತ್ರ ಪ್ರತಿಷ್ಠಾಪ್ಯ ಸಹ ಇದಾनीं ತಪಃ ಚಚಾರ. ತತ್ರ कीदृशः सः इति चेत् किमर्थं तपः कृतवान्? अन्ये सर्वे तपः कुर्वन्ति चेत् अस्माकं तपसः फलम् इति यदस्ति तत् फलं कः कल्पयति इति चेत् तपसः फलानां सः विधाता अस्ति. अहं किञ्चित् मम तपसा अहं किमपि प्राप्तुम् इच्छामि, एकं सुन्दरं गृहं प्राप्तुम् इच्छामि. कः विदधाति? ईश्वरः ददाति. किन्तु स्वयं तपसः फलानां विधाता यः अस्ति सः शङ्करः इदानीं पुनः तपः कुर्वन्नस्ति. यः तपसः फलानां दाता अस्ति सः एव इदानीं तपः कुर्वन्नस्ति. किमर्थं स्यात् इति चेत् कविः लिखति अत्र केनापि कामेन तपश्चचार. अस्माकं गुरवः सोतिनागराजमहोदये तस्यापि व्याख्यानं कुर्वन्ति. कवयः सर्वमपि विषयं वदन्ति एव इति न, यत्र वक्तुमेव न शक्यते तत्र तथैव परित्यजन्ति इति. इदानीं शङ्करः एव तपः आचरन् अस्ति, सर्वेषां तपसां फलानि सः ददाति. तादृशः शङ्करः केन कामेन तपः कृतवान् स्यात् इति चेत् केनापि कामेन. इत्युक्ते कामः कः इति चेत् वयं वक्तुं न शक्नुमः, वचसाम् अगोचरं तादृशम् इति कविः वदति. अतः एतादृशस्य शब्दस्य प्रयोगं करोति. केनापि कामेन तपश्चचार. किमिति वयं वक्तुं न शक्नुमः. केनापि इति कथयति चेत् वक्तुम् अशक्यम् इत्यर्थः. वयं वक्तुं न शक्नुमः शङ्करः केन निमित्तेन तपः आचरितवान्, केनापि कामेन तपश्चचार. इत्येव काव्यस्य ध्वन्यर्थः इति कथ्यते. यः अनन्तरं बहुचिन्तनेन अस्माकं बुद्धिपथं कदाचित् आगच्छति तादृशः अर्थः भवति. उत्तमः कविः सर्वमपि विषयं शब्दैः एव निवेदयति इति न. किमर्थमिति चेत् सर्वं शब्दैः वक्तुं न शक्यते. एकः सिद्धान्तः अलङ्कारिकाणां. बहवः श्रीमद्रामायणं पठित्वा कदाचित् वदन्ति रामायणे सीतायाः दुःखं सर्वं बहु वर्णितमस्ति, वाल्मीकिः बहु सम्यक् वर्णितवान् अस्ति. किन्तु लक्ष्मणस्य पत्नी अस्ति किल उर्मिला, या लक्ष्मणं परित्यज्य तावन्ति वर्षाणि अत्र स्थितवती, तस्याः कियत् दुःखं स्यात्. वाल्मीकिः तस्य वर्णनमेव न कृतवान् अस्ति. अतः उर्मिलायाः विषये वाल्मीकिमहर्षिणा अन्याय्यम् आचरितम् इत्यपि स्त्रीवादिनः केचन वदन्ति. कदाचित् अहं कदाचित् अस्माकं गुरून् पृष्टवान्, एवं वदन्ति खलु महोदयः इति. ते तदेव उक्तवन्तः, कविः कांश्चित् अंशान् न वदति, तस्य सहैव अर्थः. सीतायाः दुःखस्य वर्णनं कृतमस्ति, ऊर्मिलायाः दुःखमेव न भवति इत्यर्थः न. ऊर्मिलायाः तादृशं दुःखमासीत् यत् वर्णनं कर्तुमेव न शक्यं निश्चयेन. अत एव वाल्मीकिः न लिखितवान्. वर्णनातीतम् इति एवमपि भवितुम् अर्हति कदाचित्. किमर्थम् उक्तवान् इति चेत् शङ्करः अत्र तपः आचरितवान्. केन कामेन इति चेत् वक्तुं न शक्नोति. अतः कालिदासः लिखति केनापि कामेन तपश्चचार. अतः तत्र नाम हिमालयस्य प्रस्थे समित्समिद्धम् अग्निम् आदाय, समित्समिद्धं काष्ठैः उद्दीपितं स्वस्य मूर्त्यन्तरं, स्वस्येव अन्यां मूर्तिं, तादृशम् अग्निं स्वस्य मूर्त्यन्तरं स्वमेव निधाय प्रतिष्ठाप्य अष्टमूर्तिः शङ्करः तपसः फलानां स्वयं विधाता. यः सर्वेषां तपसां फलानां विधाता अस्ति, विधाता दाता सः अस्ति, सः एव केनापि कामेन तपः चचार. एवम् अन्वयः.
सर्वे शब्दाः ज्ञाताः? प्रथमवाक्यं पुनः तत्र नाम तस्मिन् हिमाद्रेः प्रस्थे समित्समिध्यम् अग्निम् आधाय मूर्त्यन्तरं तदेव मूर्त्यन्तरं स्वम् अग्निम् आधाय इति तत्र अन्वयः अष्टमूर्तिः तपसः फलानां स्वयं विधाता सः अष्टमूर्तिः केनापि कामेन तपः चचार तपसः आचरणं कृतवान् तद्राग्निमाधाय समिद्धम् स्वमेव मूर्त्यन्तरमष्टमूर्तिः स्वयं विधाता तपसः फलानां केनापि कामेन तपश्चचार अनर्घ्यमर्घ्येण तमद्रिनाथः स्वर्गौकसामर्चितमर्चयित्वा आराधनायास्य सखी समेताम् समादिदेशप्रयतां तनूजाम् अनर्घ्यम् अर्घ्येण तम् अद्रिनाथः स्वर्गौकसाम् अर्चितम् अर्चयित्वा आराधनाय अस्य सखी समेतां समादिदेश प्रयतां तनूजाम् हिमालयः वार्तां ज्ञातवान् किमिति शङ्करः इदानीं मम प्रस्थमेव आगतवान् अस्ति सानुप्रदेशं हिमालयस्य सानुप्रदेशमेव आगतवान् अस्ति शङ्करः किमर्थमिति चेत् तपः आचरितुं सः आगतवान् अस्ति इति सः विषयं ज्ञातवान् शङ्करः कीदृशः इति चेत् अनर्घ्यः यस्य मूल्यमेव नास्ति अमूल्यः इत्युक्ते मूल्यमेव नास्ति इति न मूल्यं कियदिति वक्तुमेव न शक्यते अमूल्यः तादृशः अनर्घ्यः तादृशम् अनर्घ्यम् अद्रिनाथः पर्वतराजः एषः हिमालयः अद्रिनाथः तथैव स्वर्गौकसाम् अर्चितं शङ्करं स्वर्गौकसः स्वर्गः एव ओकः ओकः नाम वासः येषां ते नाम स्वर्गौकसः नाम देवाः देवानाम् अर्चितं नाम देवैः अर्चितः देवानां पूज्यः इत्यर्थः शङ्करः दिवौकसाम् अर्चितं स्वर्गौकसाम् अर्चितं तं शङ्करम् अर्घ्येण अर्चयित्वा यदा शङ्करः आगतवान् तस्मै सः अर्घ्यं दत्तवान् अर्घ्यं पाद्यम् इत्यादि शब्दाः श्रुताः किल पूजानिमित्तं यदुच्च उपयुज्यते जलादिकं तादृशम् अर्घ्यं दत्वा अर्घ्येण तम् अर्चयित्वा अनन्तरं सः स्वस्य सानुप्रदेशे तपः आचरितुम् अवसरं दत्तवान् तस्मै तथैव तस्य परिचर्या करणीया तदर्थं सः तस्य आराधनाय स्वकीयां तनूजां सः प्रेषितवान् तनुजा एव तनूजा सा तनूजा एका एव न सखी समेत तया सह सखीद्वयं प्रेषितवान् यस्य ययोः नाम एका जया इति अन्या विजया इति तन्नामकसखीद्वयं ते द्वे अपि योजयित्वा सः पार्वतीं प्रयतां तनूजां प्रयताम् अत्यन्तं विनीतां विनयशीलां पुत्रीं सा समादिदेश शङ्करः अस्माकं प्रस्थे सानुप्रदेशे इदानीं तपः आचरति तस्य परिचर्या करणीया क्रियताम् इति पुत्रीं तथैव तस्याः सखीद्वयं च सः आदिष्टवान् समादिदेश तर्हि अनर्घ्यं स्वर्गौकसाम् अर्चितं तम् अद्रिनाथः अर्घ्येण अर्चयित्वा अस्य आराधनाय तस्य परिचर्यायै इत्यर्थः आराधनाय सखी समेतां प्रयतां तनूजां समादिदेश पुनः एकवारम् अन्वयं वदामि
ಅನರ್ಘ್ಯಂ ಸ್ವರ್ಗೌಕಸಾಂ ಅರ್ಚಿತಂ ತಂ ಅದ್ರಿನಾಥಃ ಅರ್ಘ್ಯೇಣ ಅರ್ಚಯಿತ್ವಾ ಅಸ್ಯ ಆರಾಧನಾಯ ಪ್ರಯತಾಂ ತನೂಜಾಂ ಸಖೀ ಸಮೇತಾಂ ಸಮಾಧಿದೇಶ. ज्ञाताः सर्वे शब्दाः? पुनः वक्तव्यम्? अर्थः वक्तव्यो वा अन्वयः वक्तव्यो? अर्थः. तदेव शङ्करः यदा हिमालयं प्रति आगतवान्, कीदृशः शङ्करः इति चेत् स्वर्गौकसामपि अर्चितः, देवानामपि पूज्यः. नाम शङ्करं देवाः अपि पूजयन्ति खलु, अतः देवानामपि पूजितं नाम पूजयितुं योग्यं तादृशं शङ्करम्. अद्रिनाथ हिमालयः किं कृतवान् इति चेत् अर्घ्येण अर्चयित्वा, अर्घ्यप्रदानेन तस्य अर्चनं कृत्वा. कोऽपि गृहं प्रति अतिथिः आगच्छति चेत् तस्य अर्घ्यपाद्यादिकं दीयते किल. शङ्करः इदानीं हिमालयस्य गृहमेव आगतवान् अस्ति, अतः अर्घ्यपाद्यादिकं दत्तवान्. सः अर्घ्येण तस्य अर्चनं कृत्वा अनन्तरं तस्य आराधनं कर्तुम्, आराधनं नाम सेवा, परिचर्या, आराधनं कर्तुं सः तनूजाम् आदिष्टवान्, पुत्रीम् आदिष्टवान्. कीदृशीं तनूजाम् इति चेत् प्रयतां विनयशीलां पुत्रीं सखी समेतां. सा केवलं न, तस्याः सखीद्वयमस्ति, सर्वामपि सः आदिष्टवान्. सखी समेतां ताम् आदिदेश. पठामः. अनर्घ्यमर्घ्येण तमद्रिनाथः स्वर्गौकसामर्चितमर्चयित्वा आराधनायास्य सखी समेतां समाधिदेश प्रयतां तनूजाम् प्रत्यर्थिभूतामपि तां समाधेः शुश्रूषमाणां गिरिशोऽनुमेने विकारहेतौ सति विक्रियन्ते येषां न चेतांसि त एव धीराः. प्रत्यर्थिभूतामपि तां समाधेः शुश्रूषमाणां गिरिशः अनुमेने विकारहेतौ सति विक्रियन्ते येषां न चेतांसि ते एव धीराः. अनन्तरं स किं कृतवान्? हिमाद्रिः स्वस्य पुत्रीमेव भवतः शुश्रूषानिमित्तं मम पुत्री भवति इति सः प्रेषितवान्. शङ्करः किं कर्तुम् आगतवान् अस्ति? तपः आचरितुम् अत्र आगतवान् अस्ति. तस्य शुश्रूषां कर्तुं बालकः न, बालिका, तत्रापि युवतिः, सा इदानीम् उमा पुरतः आगता अस्ति. ईश्वरः किं कुर्यात्? अङ्गीकुर्यात् न वा? वस्तुतः सा तपसः प्रत्यर्थीभूता, विघ्नभूता भवति. तपः कर्तुम् इच्छति चेत्, पुरतः सा अस्ति चेत् कथं तपः कुर्यात्? यद्यपि सा तपसः प्रत्यर्थीभूता, विघ्नभूता अस्ति, प्रत्यर्थीभूतामपि तां या च शुश्रूषमाणा अस्ति, एतस्य शुश्रूषां कुर्वती अस्ति, सेवां कुर्वती अस्ति. अतः शुश्रूषमाणां सा वस्तुतः तपसः नाम समाधेः प्रत्यर्थीभूता अस्ति. प्रत्यर्थीभूतामपि, तपसः प्रत्यर्थीभूतामपि शुश्रूषमाणां गिरिशः शङ्करः कथमपि अनुमेने नाम अङ्गीकृतवान्. यद्यपि तपसः विघ्नः भवेत् इति तस्य मनसि आसीत् चेदपि सः अनुमतवान्. कः? गिरिशः. अत्र शब्दः अस्ति, गिरीशः नास्ति, गिरिशः. रघुवंशेऽपि आगतः आसीत्. गिरिशः नाम गिरौ शेते इति गिरिशः. शङ्करः कुत्र शयनं करोति? पर्वते, गौरीशङ्करशिखरे खलु सः शयनं करोति. गिरौ सः शयनं करोति, गृहे नास्ति. गिरौ शेते इति गिरिशः. सः गिरिशः शुश्रूषमाणां तां पार्वतीं समाधेः प्रत्यर्थीभूता अस्ति चेदपि तां सः अनुमेने अङ्गीकृतवान्.
कालिदास अनन्तरम् एकं वाक्यं योजयति, प्रसिद्धं वाक्यमेतत्, विकारहेतौ सति विक्रियन्ते येषां न चेतांसि त एव धीराः। धीराः के इति चेत् यत्र विकारस्य हेतवः बहवः पुरतः भवन्ति तर्हि अपि यस्य मनः विकारं न प्राप्नोति सः एव धीरः। यत्र मनसः विकारस्य निमित्तं कोऽपि प्रसङ्गः नास्ति, किमपि तादृशं नास्ति, तत्र स्थित्वा ध्यानमाचरति, तथा अस्ति चेत् तत्र वैशिष्ट्यं किमपि नास्ति। मनसः विकारस्य हेतुः कोऽपि नास्ति चेत् तत्र सः ध्यानं करोति, सर्वं करोति, तत्र विशेषः कोऽपि नास्ति। यत्र विकारहेतवः बहवः भवन्ति तत्रापि विकारहेतौ सति येषां मनः विकारं न प्राप्नोति ते एव वस्तुतः धीराः। अतः इदानीं शङ्करस्य मनसः तपसः विकारहेतुः पार्वती पुरतः एव अस्ति, तर्हि अपि तस्य मनः अविचलितं तिष्ठति चेत् तदा एव सः धीरः। शङ्करः तादृशः धीरः अस्ति यस्य मनः तथा विकारं न प्राप्नोति। विकारहेतौ सति येषां चेतांसि न विक्रियन्ते, विकारं न प्राप्नुवन्ति ते एव धीराः। अतः सः स्वस्य धैर्यविषये तस्य निश्चयः आसीत्, तदर्थं सः अस्तु इति अङ्गीकृतवान्। पार्वती एव शुश्रूषां कर्तुम् आगतवती, अस्तु करोतु इति सः अङ्गीकृतवान्। अतः तपसे समाधेः प्रत्यर्थीभूतामपि शुश्रूषमाणां तां गिरिशः अनुमेने अङ्गीकृतवान्। तत्र द्वितीयं वाक्यं, वाक्यद्वयमस्ति, विकारहेतौ सति येषां चेतांसि न विक्रियन्ते ते एव धीराः। अन्वयः ज्ञातो वा? पुनः वक्तार। तपसः न समाधेः प्रत्यर्थीभूतामपि तां शुश्रूषमाणां तां गिरिशः अनुमेने। विकारहेतौ सति येषां चेतांसि न विक्रियन्ते ते एव धीराः। प्रत्यर्थीभूतामपि तां समाधेः शुश्रूषमाणां गिरिशोऽनुमेने। विकारहेतौ सति विक्रियन्ते येषां न चेतांसि त एव धीराः। भविष्यतः पत्युरुमा च शम्भोः समाससाद प्रतिहारभूमिम्। योगात् स चान्तः परमात्मसंज्ञम् दृष्ट्वा परं ज्योतिरुपारराम। भविष्यतः पत्युः उमा च शम्भोः समाससाद प्रतिहारभूमिम्। योगात् सः च अन्तः परमात्मसंज्ञं दृष्ट्वा परं ज्योतिः उपारराम। इदानीं पार्वती शङ्करस्य समीपम् आगतवती, परमेश्वरस्य समीपं सा आगतवती। कीदृशः सः परमेश्वरः इति चेत् भविष्यतः पतिः, भविष्यत् काले पतिः भविष्यति, अतः भविष्यतः पतिः अस्ति शङ्करः भगवान् अस्ति। तस्य शङ्करस्य प्रतिहारभूमिं, प्रतिहारशब्दस्य द्वारम् इत्यर्थः। नाटकेषु प्रतिहारी अथवा प्रतिहारी इत्युच्यते। यः द्वारे तिष्ठति द्वाररक्षकः स प्रतिहारी अथवा प्रतिहारी इति कथ्यते। तस्य प्रतिहारभूमिं नाम द्वारप्रदेशं, नाम शङ्करः यत्र तपः आचरन्नस्ति तस्य प्रदेशस्य द्वारभूतम् एकं स्थानमस्ति, तद् स्थानं प्रतिहारभूमिं सा समाससाद प्राप्तवती। अतः उमा भविष्यतः पत्युः शम्भोः प्रतिहारभूमिं समाससाद।
प्राप्तवती इत्यर्थः। आगतवती प्राप्तवती। पूर्वतनपद्ये अस्ति किल, हिमालयः आदिष्टवान्, भवती गत्वा शङ्करस्य सेवां करोतु इति सः आदिष्टवान्। अतः सा पितुः आज्ञां शिरसा धृत्वा शङ्करः यत्र तपः आचरन् अस्ति तस्य स्थानस्य द्वारप्रदेशं सा आगतवती प्राप्तवती अस्ति। अत्रान्तरे शङ्करः यः अस्ति सः योगात् सचान्तः परमात्मसंज्ञं दृष्ट्वा परं ज्योतिरुपारराम। सः तपः कुर्वन् आसीत्, योगं कुर्वन् आसीत्। योगात् सः अन्तः विद्यमानं परमात्मसंज्ञं परं ज्योतिः, सः तस्य अन्तरङ्गे विद्यमानं परमात्मानं सः दृष्टवान्। सः परमात्मा कीदृशः अस्ति इति चेत् ज्योतिस्वरूपः अस्ति, परञ्ज्योतिस्वरूपः अस्ति। अतः परञ्ज्योतिस्वरूपं परमात्मनामकं दृष्ट्वा सः उपारराम। तावता सः ईश्वरः स्वस्य अन्तरङ्गे वर्तमानं परमात्मनामकं परं ज्योतिः यदस्ति तद्दृष्ट्वा सः समाधितः उपरतः अभूत्। एकवारं दृष्ट्वा सः समाधिं समापितवान् इव, समाधितः एकवारं सः उपरतः अभूत्। यदा पार्वती आगतवती तावति काले सः दीर्घं तपः कुर्वन् आसीत्। तन्मध्ये सः अन्तरङ्गे परमात्मानं सः दृष्टवान्। कीदृशं परमात्मानम् इति चेत् ज्योतिस्वरूपं पराज्योतिः, तादृशं यं परमात्मानं परं ज्योतिः, तादृशं परमात्मसंज्ञं सः दृष्ट्वा तदनन्तरं सः समाधेः उपरतः अभवत्। समाधिमग्नाः अपि सर्वदा समाधावेव भवन्ति इति न, कञ्चित् कालं बाह्यव्यापारमपि पश्यन्ति। अतः शङ्करः कञ्चित् कालं यावत् इदानीं समाधेः उपरतः अभूत्। पार्वती तस्य द्वारप्रदेशम् आगतवती, शङ्करः समाधितः उपरतः अभूत्। किमर्थं कालिदासेव वदन्नस्ति इति चेत् अनन्तरं पार्वती यदा शुश्रूषां करोति तदा शङ्करः तां पश्येत्, तदा मन्मथः बाणप्रयोगं कुर्यात्, तदर्थम् अवसरं कल्पयितुमेव कालिदासः वदन्नस्ति कञ्चित् कालं यावत् सः समाधेः उपरतः अभूत् इति वदन्नस्ति। तत्र वाक्यद्वयमस्ति। उमा भविष्यतः पत्युः शम्भोः प्रतिहारभूमिं समाससाद इति एकं वाक्यं। द्वितीयं वाक्यं सः शङ्करः योगात् अन्तः परमात्मसंज्ञं परं ज्योतिः दृष्ट्वा उपारराम। उपारराम आयतम, उपरतः अभूत् इत्यर्थः। उपारराम, उपरतः अभूत्। योगात् सः इदानीं बहिर्मुखः भवति इति तात्पर्यम्। उपारतः उपरराम, उपारराम, उपरतः अभूत् इत्यर्थः। अन्वयः पुनः। उमा भविष्यतः पत्युः शम्भोः प्रतिहारभूमिं समाससाद एकं वाक्यं। द्वितीयं वाक्यं सः शम्भुः योगात् अन्तः परमात्मसंज्ञं परं ज्योतिः दृष्ट्वा उपारराम। भविष्यतः पत्युरुमा च शम्भोः समाससाद प्रतिहारभूमिं योगात् सचान्तः परमात्मसंज्ञं दृष्ट्वा परं ज्योतिरुपारराम। इतः अग्रे तृतीयसर्गस्य श्लोकाः सन्ति। वयं द्वितीयसर्गतः एकं श्लोकमपि न स्वीकृतवन्तः। द्वितीयसर्गे किमस्ति? सर्वेपि देवाः गत्वा ब्रह्माणं प्रार्थयन्ते, ब्रह्मस्तवनमेव अस्ति। तृतीयसर्गे इदानीं मध्ये बहुकालं परित्यज्य अनन्तरम् इदानीम् अत्र आगताः स्मः। अग्रे तस्मै शशंस प्रणिपत्य नन्दी शुश्रूषया शैलसुतामुपेताम् प्रवेशयामास च भर्तुरेणाम् भ्रूक्षेपमात्रानुमतप्रवेशाम् तस्मै शशंस प्रणिपत्य नन्दी
ಶುಶ್ರೂಷಯ ಶೈಲಸತಾಂ ಉಪೇತಾಂ ಪ್ರವೇಶಯಾಮಾಸ ಚ ಭರ್ತುಃ ಏನಾಂ ಭ್ರೂಕ್ಷೇಪ ಮಾತ್ರಾನುಮತ ಪ್ರವೇಶಾಂ. ಇದಾनीं ಈಶ್ವರः ಯತ್ರ ತಪಃ ಆಚರನ್ನಾಸೀತ್ ತಸ್ಯ ದ್ವಾರದೇಶಪರ್ಯಂತಂ ಪಾರ್ವತಿ ಆಗತವತಿ ಅಸ್ತಿ. ततः अग्रे गन्तुं तस्याः साक्षात् अनुमतिः नास्ति. किमर्थमिति चेत् तत्र एकः रक्षकः अस्ति. शिवः गणैः सह तत्र निवसति स्म. गणैः सह एव तपः चरितुं गतवान्. तस्य रक्षकरूपेण कः अस्ति इति चेत् नन्दी अस्ति. सः नन्दी स्थितः आसीत्. सः इदानीं पार्वती आगतवस्ति इति प्रथमं सः वार्तां सः ज्ञातवान्. अतः सः नन्दी शैलसुता इदानीम् आगता अस्ति. हिमराजस्य पुत्री पार्वती अस्ति, आगतवती अस्ति. किमर्थम् आगतवती अस्ति इति चेत् शुश्रूषया, शुश्रूषां कर्तुम् इच्छया, सेवां कर्तुम् इच्छा अस्ति. तया शुश्रूषया सा इदानीं शैलदुहिता आगता अस्ति. सः ज्ञातवान्. सः गत्वा शङ्करं तां वार्तां निवेदितवान्. किं कृत्वा इति चेत् प्रणिपत्य नमस्कारं कृत्वा सः शङ्करस्य समीपं गत्वा प्रणिपत्य नन्दी शैलदुहितां शुश्रूषया उपेतां सः निवेदितवान्. गत्वा तस्मै शशंस उक्तवान्. सः निवेदितवान्, पर्वतराजस्य पुत्री पार्वती नाम्नी भवतः शुश्रूषां करोमि इति आगतवती अस्ति इति. सः किं करणीयं? श्रुत्वा देवः प्रमाणम् इति नाटके उच्यते किल. एवं काचिदागता अस्ति, किं करणीयम् इति सः पृष्टवान्. तदा शङ्करः भ्रूक्षेपमात्रानुमतप्रवेशः, सा अस्तु सा आगच्छतु इति किमपि न उक्तवान्. केवलं भ्रूचालनेन भ्रूक्षेपेण तस्य आगमनं सः अनुमतवान्. न वा? कदाचित् गुरुचरणाः सर्वं न वदन्ति, किं केवलं संज्ञया दर्शयन्ति. आगम्यतामिति वा गम्यतामिति वा कदाचित् न वा, केवलं संज्ञया दर्शयन्ति. एवमेव इदानीं भ्रूक्षेपमात्रानुमतप्रवेशां, भ्रूक्षेपः, भ्रुवः क्षेपः नाम तस्य अभिनयः, भ्रूक्षेपरूपेण तस्य आगमनम् अनुमतं, तस्याः प्रवेशः अनुमतः इति प्रदर्शितवान्. अतः भ्रूक्षेपमात्रानुमतप्रवेशः अस्ति पार्वती. तादृशीं भ्रूक्षेपमात्रानुमतप्रवेशां येनां प्रवेशयामास. कस्य भ्रूक्षेपः? भर्तुः. भर्तुः भ्रूक्षेपमात्रानुमतप्रवेशां येनां पार्वती नन्दी अन्तः प्रवेशयामास. तस्याः अन्तः आगमनाय सः अवसरं कल्पितवान्. अतः अत्रापि वाक्यद्वयमस्ति. तस्मै शङ्कराय प्रणिपत्य नन्दी उपेतां शुश्रूषया उपेतां शैलसुतां शशंस. आयते किल. शुश्रूषया उपेतां तां पार्वतीं, शुश्रूषया उपेतां शैलसुतां नन्दी तस्मै शशंस उक्तवान् इत्यर्थः, निवेदितवान्. अनन्तरं भ्रूक्षेपमात्रानुमतप्रवेशां येनां, पूर्वं भर्तुः योजनीयं. भर्तुः भ्रूक्षेपमात्रानुमतप्रवेशां येनां प्रवेशयामास. नन्दी एव अन्तः प्रवेशयामास. प्रश्नः अस्ति वा? कः? नन्दी. नन्दी प्रवेशयामास, अन्तः प्रवेशितवान्. नाम बलात् प्रवेशनं न, भवती गन्तुमर्हति इति सः अन्तः गमनाय सः अनुमतिं दत्तवान्. सः प्रवेशयति. गुरूणां दर्शनं करणीयं चेत् तत्र वयं गच्छामः चेत् मार्गमध्ये एव अस्माकं कः दीपकमहोदयः सः भवति. सः अनन्तरम् अन्यः कोऽपि अस्ति चेत् प्रतीक्षां कृत्वा सः गच्छति चेत् अस्मान् प्रवेशयति. अनन्तरं नाम प्रवेशयामास, एवं सः प्रवेशयति. एवमेव इदानीं नन्दी शङ्करं पृष्टवान्, अनुमतिं पृष्टवान्. शङ्करः किं कृतवान् इति चेत् भ्रूक्षेपमात्रेण अनुमतिं दत्तवान्. अतः भ्रूक्षेपमात्रेण तस्याः आगमनम् अनुमतम् अभवत्. अतः भ्रूक्षेपमात्रानुमतप्रवेशा पार्वती अभवत्. तादृशीं पार्वतीं नन्दी अन्तः प्रवेशयामास.
अन्तः प्रवेष्टुम् अवसरं कल्पितवान् इति तात्पर्यम्। अतः द्वितीयं वाक्यं भर्तुः भ्रूक्षेपमात्रानुमतप्रवेशां येनां नन्दी प्रवेशयामास। वाक्यद्वयस्यापि कर्ता सः एक एव, नन्दी एव, सः प्रवेशयामास। ज्ञातं? ज्ञातः शब्दः? तर्हि पठामः। तस्मै शशंस प्रणिपत्य नन्दी शुश्रूषया शैलसुतामुपेताम् प्रवेशयामास च भर्तुरेणाम् भ्रूक्षेपमात्रानुमतप्रवेशाम्। अनन्तरं किं भविष्यति इति अपराह्णे पश्यामः। भर्तुः येनाम् इति शब्दद्वयमस्ति। भ्रूक्षेप, कस्य भ्रूक्षेप? भर्तुः। नन्दी अस्ति किल, नन्दिनः भर्ता, भर्ता नाम यजमानः, स्वामी इत्यर्थः। नन्दी अस्ति खलु, नन्दी तु सेवकः, स्वामी कः इति चेत् शङ्करः, सः एव भर्ता। भर्तुः भ्रूक्षेपमात्रेण पार्वत्याः आगमनम् अनुमतमस्ति, तादृशी पार्वती। षष्ठीविभक्ति भर्तुः शङ्करस्य इत्यर्थः। स्वामिनः शङ्करस्य भ्रूक्षेपमात्रेण यस्याः पार्वत्याः आगमनम् अनुमतमस्ति, तादृशीं पार्वतीं। भर्तुः भ्रूक्षेपमात्रानुमतप्रवेशा एषा अस्ति, इयम् अस्ति पार्वती। तादृशीं येनाम् एषः इदानीं प्रवेशयामास, अन्तः प्रवेशितवान् नन्दी। अपराह्णे अनुवर्तयामः।